सीतापते राम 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 राम। श्री राम नाम संगीतम की जय। श्रीमद् भागवत भगवान की जय। गोपिका जीवन स्मरण गोविंदा गोविंदा। जय ஜானகி ஸ்மரணம் ஜெய ஜெய ராம ராம. அதாவது இப்போ நாம ஸ்ரீமத் பாகவதத்துல 27வது பூர்த்தி பண்ணியிருக்கோம். 28வது அத்தியாயம் பாராயணம் பண்ணலாம். ஸ்ரீமத் பாகவதே தசமஸ்கந்தே அதான் அஷ்டாவிம்சத்யாய ஸ்ரீ சுகோவாச்ச. அதாவது இல்லைன்னா நம்ம உகவத்தின தாளத்தோட பூர்த்தி பண்ணியிருக்கோம் இல்லையா, இப்போ அது மேலே பாராயணம் பண்ணணும். கோவிந்தப்பட்ட விஷயத்தோட பூர்த்தி பண்ணியிருக்கோம் இல்லையா. இப்போ 28வது அத்தியாயம் பாராயணம் பண்ணலாம். ஸ்ரீமத் பாகவதே தசமஸ்கந்தே அது அஷ்டாவிம்சாத்தியாய ஸ்ரீ சுகோவாச்ச. ஏகாதசியாம் நிராகாரः சமப்யர்ச்ச ஜனார்தனம் ஸ்நாதம் நந்தஸ்து காலிந்தியா துவாதசியாம் ஜலமாபிஷத்து தம் கிரஹித்பாணயத் மிருத்யம் வருணஸ்யாசுர அந்திகம் அவிஜ்ஞாயாசுரிம் வேளாம் பிரவிஷ்டம் உதகம் ரிஷி சக்ருஷஸ்தம் அவசியந்தः கிருஷ்ண ராமேதி கோபகாः பகவன்ஸ்தத் உபர்ஷத்ய பிதரம் வருணாகிருதம் ததந்திகம் கதோ ராஜன் ஸ்வானம் அபயதோ விபுः प्राप्तं वीक्ष ऋषिकेशं लोकपालः सपर्यया महत्यपूजयित्वा आह तत्दर्शनमहोत्सवः। वर्णोवाच आत्यमे निपृतो देहो अत्यैवार्थो अधिगतप्रभुः तत्पादपाच भगवान् नवाबुः पारमात्मनः नमस्तुभ्यं भगवते ब्रह्मणे परमात्मने यत्र श्रूयते माया लोकसृष्टिविकल्पना अजानता मामकेन मूढ़ेन अखाद्य वेदिना आनित अयम दव पिता तत् भगवान संतमर्हति ममाप्य अनुग्रहं कृष्ण कर्तुमर्हस्याशेषतृके गोविंद दीयतां वेश पिता मे पुत्रवत्सल। श्रीशुवाच एवं प्रसादित कृष्णो भगवान ईश्वरेश्वरः आदायाहात् स्वपितरं पन्तोनं चावहन्ने मुदं नन्दस्त्वम् इन्द्रियं दृष्ट्वा लोकपालं महोदयं कृष्णे च सन्निधिं देशम् न्यादिप्यो विस्मित अब्रवीत् देतु औत्सुक्य दियो राजन् मत्तः वस्तमेश्वरम् अविनस्वगतिं सूक्ष्मम् उपादास्त्यत् अधीश्वरः इति स्वानं स्वभगवान् विज्ञाय अखिलतृक् स्वयं संकल्प सिद्धये देशां कृपयेदित् अचिन्तयत् जनो बहिर्लोक यस्मिन् अविद्य कामकर्मभिः उच्चावचासु गतिषु न वेदस्वां गतिं ब्रह्मन् यदि संचिन्त्य भगवान् महाकारुणिको हरिः दर्शयामास लोकं स्वं गोपानं तपसः परं सत्यं ज्ञानम् अनन्तं यत् ब्रह्मज्योतिः सनातनं सत्यं ज्ञानम् अनन्तं यत् ब्रह्मज्योतिः सनातनं यत् पश्यन्ति मुनयः गुणापाय समाहितः यद् ब्रह्महृदं नीता मक्न कृष्णेन चोत्रुदाः तादृशो ब्राह्मणो लोकं यत्र क्रूरो अध्यघात् पुरा नन्दादयस्ततं दृष्ट्वा परमाणुं च निर्वृतः कृष्णं च तत्र छन्दोभिः स्तूयमानं सुविस्मिताः। श्रीमद्भागवते महापुराणे पारमहंस्यां दशमस्कन्धे पूर्वार्थे अष्टाविंशोऽध्यायः श्रीहरिनवशताधिकः गोपिकाजीवनस्मरणं गोविन्द गोविन्द। जय ஜானகி जय जय राम राम। அருமையான ராசலீலை ஆரம்பம் பார்க்கலாம். அது ஏகோனத்ரிंशो अध्यायः श्री शुकोवाच भगवान् श्री शुकोवाच भगवान् विदारात्रि शारदोत्पुल्लमल्लिका वीक्षरन्तं मनश्चक्रयोगमायाम् उपासितः ततोडराज खगुभकरैर्मुखं प्राच विलिम्बन्नरुणेन सन्तमैः सशनीनाम् उदगाचुचो मृजन् प्रियप्रियाय इव दीर्घदर्शनः दृष्ट्वा कुमुद्वन्तमखण्डं मण्डलं रमाणनावं नवकुङ्कुमारुणमवनं च
तत्कोमलकोऽपिरञ्चितं चकौ कलमुखं वामतृषां मनोहरं विसंवेगीतं तदनङ्कवर्तनं प्रजस्त्रियः कृष्णगृहीतमानसाः। आज अन्योन्यम अलक्षितोद्यमाः स यत्र फलन्तो जबलोलकुण्डलाः दुहन्त्यो अव्ययोः कश्चित् दोहम यत्वा समुत्सुकाः वयो आदेशस्य संज्ञा संज्ञावम् अणुत्वास्य अपराः ययोः परिवेशयन्त्यस्तत्हित्वा पाययन्त्य शिशुन्पयः शुश्रूषन्त्य पदं कश्चित् अश्नन्त्यो अभास्य भोजनं लिम्पत्यः प्रभुजन्त्यो अंजन्त्य काश्च लोचने व्यत्यस्तवत्साभरणः काश्चित् कृष्णान्तिकं ययुः दावाद्यमानः परिभिः पितृभिर्भ्रातृबन्धुभिः गोविन्दापहृदात्मानो न निवर्तन्तमोहिताः अन्तर्गतगताः काश्चित् गोप्यः आळुत्तविनिर्गमाः कृष्णं तद्भावनायुक्ता तज्जन्मीलितलोचनाः दुत्सह प्रेष्ठ विरह तीव्रताप दुदाशुपाः ध्यानप्राप्ताच्युताश्लेष निर्वृत्यः क्षीणमङ्गलः तमेव परमात्मानं जारबुद्ध्याभिः सङ्गताः जहुर्गुणमयं देहं सत्यः प्रक्षिणवन्तनाः। राजवाच कृष्णं वदो परं कान्तं नदु ब्रह्मदया मुने गुणप्रवाहोपरमस्तासां गुणदीयां कथं शिशुकोच उक्तं पुरस्तादेदत्ते दैत्यः सिद्धिं यदा गतः तुषन्नभि ऋषिकेशं किमुदादोक्षजत्प्रियः गृणं निश्चयसार्तायः व्यक्तिर्बहवदो नृप अव्ययस्य अप्रमेयस्य निर्गुणस्य गुणात्मनः कामं क्रोधं भयं स्नेहम् ऐक्यं सौहृदं ये च नित्यं हरो वेद ततो यान्ति तन्मयतां हिते न चैवं विस्मयः कार्यो भवदा भगवत्यजे योगेश्वरेश्वरे कृष्णे यद एतत् विमुच्यते तस्वान्तिकम् आयात भगवान् व्रजयोषितः अवदत्ते भरतं श्रेष्ठो वाचवेशे विमोहयन् श्रीभगवानुवाच स्वागतं वो महाभागः प्रियं किं करवाणि वः प्रजस्यानामयं कश्चित् बृहदागमनकारणं राजन् येषां घोररूपा घोरसत्त्वनिषेविता प्रदीयाद प्रजन् देहस्तेयं स्त्रीभिः सुमत्यमः मातरः पितरः पुत्रः भ्रातरः पदयश्च वः विषण्वन्ति शवस्यन्तो मा कृत्वं बन्धुसात्वसं दष्टं वनं कुसुमितं रागेशकरञ्चितं यमुना नील लीलैजत् तरुपल्लवशोभितं तज्जातमाचिरं गोष्ठं शुश्रूषत्वं पदिन्न सदिः तन्तन्ति वत्सबालश्च तान् पाययेत दुष्यते अथवा मदविस्नेहात् भक्त्या यन्त्रित आशयाः आहता शिववर्णं वः प्रीयन्ते मय्यजन्तवः बद्धशुश्रूषणं श्रेणां परो धर्मह्यमायया तद्बन्धुलं च कल्याण्यः प्रजानं चाणुपोषणं दुत्शिर दुर्भगो वृत्तो जडो रोगी अदनो अभिवा पदि स्त्रीभिर्नहातव्यो लोकेप्सुभिर् अपादगी अस्वर्ग्यम् आयुषस्यं च फल्कु स्वच्छं भयावहं जुगोपचितं च सर्वत्र औपपत्यं कुलस्त्रियाः श्रवणदर्शनात् ध्यानान्मयि भावो अणुकीर्तनात् न तथा सन्निकर्षेण तदीयाद ततो गृहान् शिशुवाच इति विप्रियमाहर्ण्य गोप्यः गोविन्दभाषितं विषण्णभक्तसङ्कल्पश्चिन्तामापुर्दुरत्ययां कृत्वा महान् जप सुच स्वसनेन असुष्यत् बिम्बाधराणि चरणेन भुवम विलिखन्त्यः अश्रुपात्यं मशिभिः कुजकुङ्कुमाणिः तस्तुर्भजन्त्य पुरुदुःखपरा अस्मदृष्णिं प्रेष्ठं प्रियतरमिव प्रतिभाषमाणं कृष्णं तदत्त विनिवर्तित सर्वकामः नेत्रे विसृज्य नेत्रे विमृज्य रुधिरोपहदे स्म किञ्चिन् संरम्भगद्गद गिरो अप्रुवधानुरक्ताः गोप्यूछो मयिवं विभो अर्हति भवान् गदितं रसं सन्त्यञ्च सर्वविषयं स्तव पादमूलं भक्ता भजस्पतरवक्रह मास्तिचास्मान् देवो यदा आदिपुरुषो भजते मुमुक्षुन् यत्पत्यपत्य सुहृदाम् अणुवृत्तिरङ्गस्त्रीणां स्वधर्म यदि स्वधर्मविदा त्वयोक्तम् अस्तेवं यत् उपदेशपदे त्वयीशे प्रेष्टो भवस्तनुभृतां किल बन्तरात्मा कुर्वन्ति हि त्वयि हृदीं कुशलास्म आत्मन् नित्यप्रिये पदिसुतादिभिरार्तितैः किं तन्न प्रसिद्ध परमेश्वरमास्मचिन्त्या आशां मृदं त्वयि चिरात्
अरविंद नेत्र चित्तं सुखेन भवता अपहृतं गृहेषु यन्निर्विशत्युद हरावपि गृह्यकृत्ये पादो पदं न चरदस्तव पादमूलात् याम कथम विचमतो हरवामि किं वा चिञ्जाङ्ग नस्तत् अधर्मावृत पूरकेन आशा बलोक कलकीत जहुर्च्याग्निं नो चेत् वयं गर्हजान्ति युवयुक्त देह ध्यानेन याम पदयोः पदवीं सगेदे यस्कं भुजाकृतपपादतलं रमायां तत्तक्षणं क्वचित् अरण्यं जनप्रियस्य अस्प्राक्ष्म तद्प्रभृतिर्नान्यं समक्षमङ्ग साधुं त्वया अभिरविदा वदपारयामः। श्रीयत् पदाम्बुज रजश्चगमे तुलस्यः लब्ध्वा विवक्षसि पदं किल वृत्तिजुष्टं यस्य सुवेक्षण हृदे अन्यसुरप्रयासस्तद्वत् वयं च तव पादरज प्रपन्नाः तन्न प्रसिद्ध विजनार्दन दे अङ्घ्रिमूलं प्राप्ता विसृज्य वसतिस्त्वत् उपासनाशाः तत्सुन्दरस्मिदं निरीक्षण तीव्रकामाः तत्तात्मनं पुरुषपोषण देहि दास्यं वीक्ष्यालका वृतं मुखं श्री कंडस्थलाधर सुसुतं हसितावलोकं तत्ता वयं च भुजदण्डयुगं विलोक्य वक्षश्रियैः रमणं च भवामदास्यः हास्त्रियङ्गते खलपदायुधम् उच्चितेन सम्मोहित आर्यचरितान् चले त्रिलोक्यां त्रैलोक्य सौभगमिदमच्च निरीक्षरूपं यत् गोत्ज श्रममृगाः पुलकाञ्ज बिभ्रन् व्यक्तं भवान् प्रजभयाद्दिहरो अभिजातो देवो यदा आदिपुरुषः सुरलोको गुप्तः तन्नो विदेहि करपङ्कजमार्तपन्तो तप्तस्तनेषु च शिरत्सु च किङ्करीणां श्रीशुवाच इति विक्लविदं दासं श्रुत्वा योगेश्वरेश्वरः तदस्य सदीं गोभिर् आत्मरामो अप्यरीरमत् दाभिः समेदाभिरुदारचेष्टितः प्रियक्षणोत्पुल्लमुखीभिरच्युतः उदारहासत्वज कुन्ददीदिति विरोचदहि नाङ्ग विवोडिभिर्वृतः अवगीयमाण उद्गायन् वनिता सदयोदपः मानं विप्रतवैजयन्तीं शरणमण्डयन् वनम् अत्तपूर्णम् आवश्यः गोपिभिर्वालुगान् लेमे तत्तरणानन्द कुमुदामोदवायुनां बाहुप्रसार परिरम्भ करालगोरु निविस्तनालवण नर्मन्नहाक्रपादिः शैल्यावलोक हरि असिदिर्भजसुन्दरीणाम् उत्तम भयन् रतिपतिम रामयान् चकार एवं भगवतः कृष्णः लप्तमानः महात्मनः आत्मानं स्त्रीणां मानिन्यो अप्यधिकं भवे तासां तत्तु सौभगमतं वीक्ष्यमाणं च केशवः प्रशमाय प्रसादाय तत्रैव अन्तर्दीयते श्री हरिनमः श्री नमः अभिवाजुनस्म गोविन्द गोविन्द रासलीलिக்கு உரியமான அர்த்தம் தான் கிருஷ்ணன். अद त्रिंशद्याः श्रीशुवाच अन्तर्हृदे भगवति सहसैव वचाङ्कनाः आदप्यम् अचक्षाणाः करिण्यैव योधवमं गत्यानुरागस्मिद विप्रमेक्षितै मनोरमालाभ विहार विप्रमिः आश्रितचित्तः प्रमद रमापदेस्तास्ता रजष्टा जगृहस्तदात्मिकाः गदेस्मिद प्रेक्षण भाषणादिषु प्रिया प्रियस्य प्रतिरूढमूर्तयः असावहं स्थित्याबलास्तदात्मिका नैवेदिषु कृष्णविहार विभ्रमाः आयन्ते उच्चरममेव संहदा विचिक्युर् उन्मत्तगवत् वनात् वनं प्रप्रचुर् आकाशवदन्तरं बहिर्भूदेशचन्दं पुरुषं वनस्पतिन् दृष्टो वा कश्चिदस्मत् रक्षण्यक्रोधनो मनः अन्धसोनं पदो कृत्वा प्रेमः सावलोकनिः कश्चित् गुरवकाशोक नागपन्नाग चम्पकाः रामानुजो मानिनीनामिदो दर्पहरस्मितः कश्चित् तुलसी कल्याणी गोविंद चरणप्रिये सहत्वाली कुलर्विप्रते दृष्टस्ते आदिप्रियो अच्युतः मारुत्यदर्शी
वह कश्चिन् मल्लिके जाति योदिके प्रीतिं वो जनयन् यादः करस्पर्शेन माधवः चोदप्रियालपणसासनं कोविदार जम्बक बिल्व बहुलप्रकदम्बनीवाः येन परात्तपवक यमुनोपकूलः संसन्त कृष्णपदवीं रहितात्मनां नः किं ते कृतं क्षिति तपोपद केशवाङ्घ्रि स्पर्शोत्सवोत्पुलगिताङ्गुरुहै पिबासि अप्यङ्ग संभव गुरुक्रम विक्रमात् आहो वराह वपुषः परिरम्भणेन अप्यन पत्नी उपगतः प्रिये गात्रे स्तन्वन रुदशां सखि सुनिर्वृतिम् अच्युतो कान्तांग संग कुचकुंगम रंजितायः कुन्दसजः कुलकुलपतेरिह वादि गन्धः बाहुप्रियांस उपदाय गृहीत पद्मो रामानुजस् तुलसिगालिकुलैर्मदान्तैः अन्वीयमाण इह वस्तरव प्रणामं किं वा विनन्तति चरण प्रणयावलोकैः पृच्छदेम तदा बाहुन् अप्यसृष्टा वनस्पतिः नूनम तत्करजस्पृष्टा विद्वत् उत्पुलघान्यहो वित्तिर्मत्तवचो गोभ्यः कृष्णान्वेषणकातराः लीला भगवतस्तास्ता क्षणचक्रुस्तदात्मिकाः हास्याचित् बोधनायान्त्याः कृष्णायान्त्यविपत्तिस्तनम् भोगायत्वा रुदत्यन्या पादाहन् सगडा यदिम पैत्यायत्वा जहाराञ्जाम् एका कृष्णार्पभावनां लिङ्गयामास काम्प्यङ्घ्रि पश्यन्ति घोषनिष्पणैः कृष्णरामा इदे देतु कोपयन्त्यश्च कश्चनः वत्सा यदिं हन्ति चान्यः नेत्रैः तु बहायदिम् आहूय दूरः यत्तत् कृष्णस्तं तमनुगुर्वतीम् वेणुं गणन्ति क्रीडन्ति मन्याः संसन्ति सात्विधिः हास्यं चित् स्वभुजं यस्यः चलन्त्याः पराधनु कृष्णाः पश्यत गतिं ललितामिति तन्मनाः महाविष्टवादवर्षाप्यं तत्राणं विहितं मया युक्तत्वैकेन हस्तेन पतन्त्युन्निदते अम्बरम् आरुह्यैः पदाक्रम्यः शिरस्याः परां दुष्टः गच्छ जातोऽहं कलाणां ननु दण्डदृक् तत्रैघो वाच हे हुव तावक्तिं पश्यतोल्पणम् चक्षुंस्यास्पविदत्वं वो विदास्यः क्षेममञ्चसा भक्तञ्जया सजा काचित् तन्वी तत्र उले गले वेदा सुतृक् विदायास्यं वेजे वेदि विडम्बणम् एवं कृष्णं पृच्छमानः वृन्दावन लतास्तरुन् रचक्षत वनोत्तेशे पदानि परमात्मनः पदानि व्यक्तमेदानि नन्दसूनुर्महात्मनः दक्ष्यन्ते हि त्वजाम्बोज वज्राङ्कुश यवादिभिः तैस्तैः पदिस्तत्पदवीम् अन्विच्छन्त्यो अकृतो अबलाः वत्तापदैः सुवृत्तानि उलक्यार्थः समब्रुवन् अस्य पदानि चैतन्हि यादाय नन्दसूनुः असंन्यस्तप्रकोष्ठाय हरेणो हरिणा यदा अनया आराधितो नृणं भगवान् हरिश्वरः यन्नो विहाय गोविन्दप्रीतो यामणयत् हरः धन्य अहो अमी हाल्यो गोविन्दाङ्घ्रि अब्जरे नवः यान् ब्रह्मेशो रमा देवी तदुर्मुज्ञ अगणुत्तये तस्या मुनिर्नक्षोभं कुर्वन्त्युच्चैः पदानि यत् ऐकाबहृत्य गोविन्दरहो पङ्क्ते अच्युतादरम न लक्ष्यन्ते पदान्यत्र तस्य नूनं तृणाङ्कुरैः कीर्तत्सुजाताङ्घ्रि तलाम् उन्निन्ये प्रेयसं प्रियः इमान् अधिकम् अग्नानि पदानि हि वहतो भवतुम् वाप्य पश्यतु कृष्णस्य वाराग्रन्थस्य कामिनः अत्रावरोपितकान्तः पुष्पहेतुर् महात्मनः अत्र प्रसूनावचयः प्रियाद्वे प्रेयसा कृतः प्रपदाक्रमणे एतेः पश्यता सकले पदे केशप्रसादनं तत्र कामिन्यः कामिना कृतम् दानि चूड यदा प्रान्तम् उपविष्टमिह ध्रुवं प्रेमे दया चात्परतः आत्मारामो अप्यकण्ठितः कामिनां दर्शयन् दैन्यं स्त्रीणां चैव दुरात्मदाम् इत्येवं दर्शयन्त्यस्तश्चेरुर्गोप्यो विच्छेदसः यां गोपीमणयत् कृष्णो विहायान्यः श्रियो वनिः सा च मेने तदात्मनं वसिष्ठं सर्वयोषितां यत्त्वा गोपीकामयान मावसव भजते प्रियः ततो गत्वा वनोत्तेशं तृप्ता केशवम् अब्रवीत् न पारयाहं चरितं नयं मां यत्र ते मनः एवमुक्तप्रिया माः स्कन्द आरुह्यतामिति
अतश्चान्तर्तते कृष्णः स वधुर् अन्वतप्यत हा नादा रमण पृष्ठ क्वासि क्वासि महाभुज दास्यास्ते कृष्ण श्रवणाय मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतो मार्गं गोप्यः अभिदूरतः तत्र स प्रिय विक्लेशं मोहितोऽहं दुःखितां सखिं तया कथितमाहन्य मानप्राप्तिं च मातपात् अवमानं च दौरात्म्यात् विस्मयं परमं ययोः तदा अविशन्न वनं सन्तर्ज्योत्स्ना यावत् विभव्यते तम प्रविष्टमालक्ष्य ततो निबभृतो स्त्रियः तन्मनस्कस्तदा लाभस्तद्विशेषस्तदात्मिकः तत्पुनानेव गायन्त्यो नात्माकाराणि सस्मरुः पुनः पूर्णमाहत्य कालिन्त्यः कृष्णपावनः समवेद जगो कृष्णं तदागमनकाङ्क्षिताः श्री हरिनव शरणः गोपिकाचरणस्मरण गोविंद गोविंद அருமையான கோபிகா கீதம் படிக்கலாம். அது ஏகசத்யः गोप्युः जयतित्तेतिकं जन्मना व्रज शयद इंदिरा शश्वदत्रिः तयि ददृश्यतां दिक्षुदावगा तयि त्रिदासवस् त्वां विचिन्वदे शरददाशये साधजातसन् सरचिजोदर श्रीमुषादृशा सुरदनाददे अशुल्कदासिका वरदनिघ्नदो नेह किं वद विषजलाप्ययात् व्याळराक्षसात् वर्षमारुदात् वैद्यदानरात् वृषमयात्मजात् विश्वदोपयात् वृषभदेवयं रक्षितामुहुः न खलु गोपिका नन्दनो भवान् अखिल देहिनाम् अंतरात्मदृक् विघ्नसार्थितो विश्वगुप्तये सगवुदेयिवान् सात्वदां कुले विरचिताभयं विष्णुदुर्यदे चरणमेयुषां संसुदेर्भयात् हरसरोरुहं कान्तकामदं शिरसि देहि नः श्रीकरग्रहं व्रजजनातिहन् वीरयोषिदां निजजनस्मय त्वं सनस्मिद भज सखे भवेत् किङ्गरिस्मरणं जलरुहाननं चारुदर्शय प्रणददेहिनां पापकर्षणं तृणचरानुगं श्रीनिकेतनं फणिपणार्पितं देपताम्बुजं तृणकुचेषुण कृन्तिर्जयं मधुरया गिरा वल्गवाक्यया बुधमनोज्ञया पुष्करेक्षण विधिकरेरिमा वीरमुह्यदिर् आदरसेनुना प्याययस्पनः नभकदामृतं तप्तजीवनं कविभिरीडितं कल्मषावहं श्रवणमङ्गलं श्रीमदाततं भुवि कृणन्ति ते भूरिता जनाः रहसिदं प्रिय प्रेम वीक्षणं विहरणं च ते ध्यानमङ्गलं रहसि संविदो या हृदि स्पृश वहगनो मन शोभयन्ति चलसि यत्त्वजा चारयन् पशुन् नलिन सुन्दरं नाददे पदं चिरतृणाङ्कुरैः सीदति नः अलिलदां गमन कान्त गच्छति दिनपरीक्षये नीलकुन्दलैर् वनरुहाननं विप्रदावृतं गणरजस्फलं दर्शयन् मुहुर् मनसि नः स्मरं वीरयच्छसि प्रणतकामदं पद्मजार्चितं धरणिमण्डनं ध्येयमापदि चरणपङ्कजं सन्तमं च दे रमणनस्तनेषु अर्पयादिहन् सुरदवर्तनं शोकनाशनं सरितवेणुना सुष्ठुचुम्बितम् इदरराघवे स्मारणं नृणां विधरवीरनः दे अदरामृतम् अडदि यद्भवान् अग्निगाणनं
त्रिडिजुगायते त्वामपश्यतां कुडिलकुन्दलं श्रीमुखं च ते जड उदीक्षतां भस्मकृत्तृषां परिसुतान्वय भ्रातृबान्धवान् अधिविलङ्क्यते अन्त्यच्युता कदा कदिविदस्तवोद्गीतमोहिता विधवयोषित कस्त्यजन्निषि रहसि संविदं हृच्चयोदयं प्रहसिदाननं प्रेम वीक्षणं बृहदुरश्रियो वीक्ष्यतामदे मुहुरतिस्पृहा मुह्यते मनः व्रजवणोकसान् व्यक्तिरङ्गदे व्यजनहन्त्र्यलं विश्वमङ्गलं त्यजमनाक्षतः त्वत्स्पृहात्मनां स्वजनहृतृजां जन्निषूदनं यत्ते सुजात चरणं पुरुषं स्तनेषु वेदा शनै प्रिय दधिमहि कर्कशेषु येन लिविमरसि तत् व्यददे न किं स्वित् पूर्वादिभिर्भ्रमति धीर्भवदायुषां नः। श्री हरे नमः। गोविंद गोविंद। अदत्पादं सत्यः श्री शुगवाच इदिगोप्य प्रखायन्त्यः प्रणवन्त्यश्च चित्रदा विदुः स्वस्वरं राजन् कृष्णदर्शनलालसः तासाम् आविर्भूच्चौरिः स्मयमाणं मुखाम्बुजः पीताम्बरधर शक्तिः साक्षात् मन्मद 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 साक्षात् मन्मद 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 मन्मदः तम्बिलक्याहदं प्रश्न प्रेत्युत्पुल्लदृशो अबलाः उत्तस्त जगवत् सर्वस्तन्वः प्राणम् इवागदम काचित् करां भुजं सौरे जगृहे अंजलिना मुदा काचित् तदार तद्बाहुवंशे चन्दनरूषितं काचित् अंजलिना गृह्णात् तन्वी ताम्बूलचर्वितम् एकः तदङ्घ्रिकमलं संदत्ता स्तनयोरदत् एकः प्रकुटिमापत्यः प्रेम संरम्भ विक्वला नदी वैक्षत् कटाक्षेभिः सन्दर्शदर्शनच्छदाः अवरा निमिषतृप्यां युषाण तन्मुखाम्बुजम् आविदम् अपि न तृप्यत् सन्दस्तच्चरणं यदा तं काशनेत्रतन्त्रेण ष्यधिकृत्य निमील्य च वल्हाङ्क्य उपगुह्यास्ते योगिवानन्दसम्प्लुता सर्वस्तः केशवालोक परमोत्सव निर्वृताः जहुर्विरहजं तापं प्राच्यं प्राप्य यदा जनः ताभिर्विधूत स्वभावे भगवान् अच्युतो वृद्धः विरोचदाधिकं दादः पुरुषः शक्तिभिर्यथा दाह समादाय कालिन्त्या निर्विश्य पूर्णं विभुः वेगसद् कुन्दमन्दार सुरं यानिल षट्पदं सरच्चन्द्रांश सन्तोषस्त्वस्त दोषागतमः शिवशिवम कृष्णाय हस्ततरलाचित कोमलवालुकं तत्तर्षणह्लाद विदूदरो ऋतुजो मनोरदन्तं श्रुतयो यदा ययुः स्वैरुत्तरीयैः कुचकुङ्कुमाङ्कितैः अशिक्लुबन्नासनम् आत्मबन्धवे तत्र विष्ट भगवान् सैस्वरः योगेश्वरान्तर्हृदि कल्पिदासनः चकास गोपि परिषत् गदो अर्चितस्त्रैलोक्य लक्ष्मी एकपदम् अवर्तदत् सवादयित्वा तमनङ्गदीपनं सह सलीलक्षण विप्रमद्ब्रुवा संस्पर्शनेनाङ्ग हृदाङ्ग्रे हस्तयोः संस्तत्य ईषत्कुपिता बभाषिरे गोप्युजो भजदो अनुभजन्त्येक एतत् विपर्ययं न वयंश्च भजन्त्येक एतन्न ब्रूहि साधु भोः श्रीभगवानुवाच मिदो भजन्ति ये सख्यः स्वार्थैकान्तोत्यमाहिते न तत्र सौहृदं धर्मः स्वार्थार्थं तत्ते नान्यता भजन्त भजतो ये वै वर्णकर्णाः विद्रो यदा धर्मः निरपवादो अर्थः सौहृदं च समुद्यमः भजत अभिनवै केचित् भजन्त्य भजत उदः आत्मारामः काप्तकामः अकृतज्ञ गुरुद्रोहः नाहं तु सख्यो भजत अभिसृजन्तुन् भजामि हमेषाम् अनुवृत्तिवर्तिः यथा तनो लब्धधनेर्विनष्टः तच्चिन्तयान् यन्निवृतो न वेद एवं तत्त्वजित् लोकवेदस्मानं हिमो मया निवृत्तये अबलाः मया परोक्षं भजदा नितिरोहितं मासूयितं मार्हत तत्प्रियं प्रियः न पारयाहम निरवध्य संहिताम् अस्वसाधुकृत्यं विबुधायुषापि वः यामावुपापजन् दुर्जरगेहशृङ्गलः संरच्य तत्त्वः प्रदियाद साधना
श्री हरे नमः शरण शरण जीवन गोविंद गोविंद। अद त्रयोत्रिंशाध्यायः। श्रीशुकोवाच इत्थं भगवतो गोप्त्यः श्रुत्वा वाच सुबेसलः जहुर्विरह जम्बदावम् अदं गोपच्छिदाशिषः तत्रारभत गोविन्दो रासक्रीडामणोव्रतिः स्त्रीरत्नैरन्वितः वेद अन्योन्यं बद्धबाहुभिः वासोत्सव सम्प्रवृत्तः गोविमण्डलमण्डितः योगेश्वरेण कृष्णेन दासं मध्ये त्रयोर्त्रयोः रविष्टेन गृहीतानां कण्ठे स्वनिकटमस्त्रयः यं मञ्जेरेण नभस्पादमस्तावत् विमानसदसङ्कुलं दिवौकसां सदाराणाम् औत्सुक्या अवहृदात्मनाम् अधो दुन्दुभयो नेद निवेदः पुष्पवृष्टयः जहुर्गन्धर्वपतयः सस्त्रीकास्तत्यशो अमलम् पालयानं नौपराणां किङ्किणीनं च योषितं सप्रियाणम् अभुच्छब्दस्तुमुलो रासमण्डले तत्रादिषु शुभेदाभिर् भगवान् देवकी सदः मध्ये गमनीनं हैमानं महामरगतो यदा पादन्यासैर् भुज विदुदिभिः सस्मितभ्रुविलासे भजन् मत्ये चलकुचपडैः कुण्डलैर्गण्डलोलैः स्थित्यन्मुख्यः अवररसनाग्रन्थयः कृष्णवत्वः गायन्त्यस्तं तडिदैवं ग्रन्थयः कबररसनाग्रन्थयः कृष्णवत्वो गायन्त्यस्तं तडित दिवदा मेघचक्रे विरेजुः उच्च जगन्नृत्यमाण रक्तकण्ठ्यो रतिप्रियः कृष्णः अभिमर्शमुदितः यद्गीतेन इदम् आवृतम् आसीत् सममुखन्तेन स्वरजातिर् अमिश्रिताः औन्नन्यः वोचता तेन क्रियतः साधु सात्विति तदेव ध्रुवमुन्नन्यः तस्यै मानं च बह्वदात् आचिद्रासपरिश्रान्तः पार्श्वस्तस्य मुखदाप्रदः जक्राह बाहुना स्कन्दं स्रदत् मल्लिगाः तत्रैकांसगतं बाहुं कृष्णस्योत्पलसौरभं चन्दनालिप्तमाक्राय अष्टरोम चुचुम्बः हास्याश्चन् नाट्यविक्षिप्त कुण्डलत्वशं मण्डितं गण्डं कण्डे सन्ददत्या अदत्ताम्बूलछद्विदं नृत्यन्तिका यदि काचित् गोजन्नोपरमेखला पार्श्वस्थाच्युत हस्ताब्जं शान्तादात् स्तनयो शिवं प्रोप्त्य लप्त्वा चिदं कान्तं श्रियः एकान्तवल्लभं गृहीतखण्ड्यस्तद्दुर्भ्यां गायन्त्यस्तमं विजह्रिरे कर्णद्बलालः मृडङ्ग कपोल कर्म वक्त्रश्रियो बलयनोपरघोषवाद्यैः प्राप्य समं भगवतः नन्दुः स्वकेश शस्त्रसृजो भ्रमरगायक रासगोष्ठ्याम् एवं परिष्वङ्गकराभिमर्शं स्निग्धे क्षणोत्ताम विलासहासः रेमे रमेशो रजसुन्दरीभिर्यादार्भगः स्वप्रतिबिम्ब विप्रमः अदङ्गसङ्ग प्रमुदा कुलेन्द्रियः केशान् दुगुलम कुचपट्टिकां वा नाञ्च प्रदीव्योडमलं रजस्त्रियोः विश्वस्तमालाभरणाः गुरुतः कृष्णविक्रीडितं वीक्षः मुमुहुः केशरस्त्रियः आमतिदाः शशाङ्कस्तः सगणः विस्मितो अभवत् तत्त्वा धावन्तमात्मानः यावदिर्गोपयोषितः प्रेम स भगवंस्ताभिर् आत्मरामाभिलडयः दासम् अधिविहारेण शान्तानं पतनानि सह प्रामृजत् कर्णः प्रेम्णा शान्तमेनाङ्कपाणिना गोप्यस्फुरत् पुरडकुण्डलकुन्तलित्तिट् गण्डश्रिया सुदितहास निरीक्षणेन बाणं ततत्य ऋषभस्य जहुः कृतानि पुण्यानि तत्कररुहस्पर्श प्रमोदाः ताभिर्युतः समम् अवोहितुम् अङ्गसङ्गकृष्टस्वजः च कुचकुङ्कुम रञ्जितायाः गन्धर्वपालिभिरनुत्रित आविशत्वाः शान्तो गजैभिरिव बराडिव भिन्नसेदुः स्व अम्बस्यलम युवतिभिः परिषिच्यमाणः प्रेम्नेक्षितः प्रहसदीभिरिदस्ततो अङ्ग वैमानिकैः कुसुमवर्षिभिर्यट्यमाणो रेमे स्वयं शरदिरत्र गजन्त्रलीलः अदस्य कृष्णोपवने जलस्थल प्रसून घन्तानिल ज्येष्ठदिक्तरे सचार प्लुङ्ग प्रमदाः कणावृतो यदा मदच्छत्युत्तरतः करेणुभिः एवं शशाङ्कांसु विराजिता विष्णुषः स सत्यकामो अनुदता बलागणः शिशैव आत्मनि अवृत्त सौहृद सर्वा सरत् काव्य कथा रसाश्रयाः राजवाच संस्थापनाय धर्मस्य प्रसमाय तरस्य च
अवतीर्ण हि भगवान् अंशेन जगदीश्वरः स कथं धर्मसेदन भक्तः कर्ताभिरक्षितः तदेव महाशरत् ब्रह्मण्ड परदाराभिमर्शनम् आप्तकाम यद्वदिहि कथवान् वै जुगुप्सितम् किम् अभिप्राय एदं नः संशयं चिन्ति सुव्रतः शेषोवाच धर्म व्यतिक्रमो दृष्टः ईश्वराणां च साहसं तेजयसं न दोषाय भक्ष्णे सर्वभुजयद नैरत् समाचरज्जातुः मनसापि शनीश्वरः विनश्यत्याचरणमौट्यात् यदा रुद्रो अब्धिजं विषम् ईश्वराणां वच सत्यं तदैव आचरितं क्वचित् देशं यत्र स्ववचो युक्तं बुद्धिमांस्तदा समाचरत् कुशलाचरिते नैषां विह स्वार्थो न विद्यते विपद्यजेन वाणत्वः यर्हंकारिणां प्रभो किमुदा अखिल सत्त्वानां निर्जङ्गमत्यदिवौकसां ईशुदश्चेदिशव्याणां कुशलान्वयः यत्पादपङ्कज परागनिषेवतृप्ता यः प्रभाव विदुता अखिल कर्मबन्ताः शैरं चरन्ति मणयो अभिन्न नह्यमाणस्तस्येच्छया आत्मवशः कृत एव भवन्तः वभिन्नं तत्पदिनं च सर्वेषामेव देहिनां यो अन्तश्चरति ह्यो अध्यक्षः क्रीडने देहभागे अनुग्रहाय बोधानमन् मानुषं देहमास्थितः भजते तादृशी क्रीडः या श्रुत्वा तत्परो भवेत् नासूयन् खलकृष्णाय मोहितस्तस्य मायया मन्यमाण स्वपार्श्वस्थान् स्वान् धारण भजोगसः ब्रह्मरात्र उभावृत्ते वासुदेव अनुमोदिताः अनिच्छन्त्यो ययुर्गोप्यः स्वगृहान् भगवत्प्रियः विक्रीडितं भजवधूभिरिदं च कृष्णः सत्तान् विदो अनुशृणुयाद वर्णयेत् यः भक्तिं परां भगवती प्रतिलप्य कामं श्रुत्रोहम् आसु अभिहिनोत् अचिरेण धीरः श्रीमद्भागवते महापुराणे संहितायां अस्मत्स्कन्धे पूर्वोक्ते रासक्रीडा वर्णनं नाम त्रयस्त्रिंशोऽध्यायः। श्री हरिनम शरणं भगवद्गीतार्जुन गोविंद गोविंद अथ चतुस्त्रिंशोऽध्यायः। श्रीशुवाच एकदा देवयात्रायां गोपालः चातकौतुकः अनदित्युक्तैः प्रयुस्ते अम्बिकावनं तत्र स्नात्वा सरस्वत्यां देवं पशुपतिं विभुम् आनर्च्य अर्हणैर्भक्त्या देवीं च नृपते अम्बिकां गावः हिरण्यं वा संस्थि मधुः मत्पन्नमातृताः ब्राह्मणेभ्यः तदुः सर्वे देवान् प्रियतां विधि ऊष सरस्वती तीर्थे जलं प्रास्य दुर्लभतः अजनं ता महाभाग नन्दसुनन्तकातयः कश्चिन् महानहिस्तस्मिन् विपिनः अधिबुभुक्षितः यथोच्चया आहुतो अनन्तं शयानं पुरगो आकर्षित् स चुक्रो शाहिना ग्रस्तः कृष्ण महानयम सर्वभामो गसते तात प्रपन्नं परिमोचय तस्य चाक्रान्तितं श्रुत्वा गोपालः सरसोत्थितः तस्तं च दृष्ट्वा विप्रादः सर्वं बिभ्यदुर्मुखैः आदाल्य दह्यमानो अपि नामुञ्चत् तम् उरङ्गमः तमस्पृशत् पादाप्येत्य भगवान् सत्पदां पतिः सवै भगवतः श्रीमत् पादस्पर्श हता शुभः पेज सर्वबहुर्हितः लोभं विद्याधरार्चितं तमः पृच्छत् ऋषिकेशः प्रथमः समुपस्थितम् दीप्यमानने वपुषा पुरुषं हेममालिनं क्व भवान् परया लक्ष्म्यः रोचते अद्भुतदर्शनः कथं जिगुप्सितां येतां कदिं वः प्रापितो अवशः सर्वोवाच अहं विद्याधरः कश्चित् सुदर्शन इति क्षुदः श्रियः स्वरूपसम्पद्यः विमानेनाचरं दिशः ऋषीन् विरुवान् अङ्गिरसः प्राहसं रूपदर्पितः धैर्यमां प्रापितो योनिं प्रलप्तैः स्वेन पप्पणः सावमे अनुग्रहायैव हृदस्थैः करुणात्मभिः यदहं लोककुर्णः यत्पदा सृष्टो हता शुभः तं त्वाहं भवविदनं प्रपन्नानं भयावहम् आपृच्य शापनिर्मुक्तः पादस्पर्शात् तमीवहन् प्रपन्नस्मि महायोगिन महापुरुष सत्पदे अनुजानीहि मां देवः सर्वलोकेश्वरेश्वरः ब्रह्मदण्डात् विमुक्ताहं सत्यस्ते अच्युतदर्शनात् यन्नाम कृष्णन् अखिलान् श्रोत्रन् आत्मानं एव च सत्यपुणादिकं भूयस्तस्य स्पृष्टः पदा हि ते इत्यनुज्ञाप्यदासास्कं परिक्रम्य अभिवन्त्य च सुदर्शनो दिवं जातः कृच्छानन्तश्च मोचितः निशाम्य कृष्णस्य तमात्मदेवैभवं रजोगसां विस्मृतचेतसस्ततः समाप्य तस्मिन् प्रिय नियमं पुनर्व्रजम् द्रवायुयस्त्वस्ते हृदयन्त आतुराः कदाचित् तद्गोविन्दः रामचात्पुरविक्रमः विजहदुर्वने राज्यमध्यगौ
रजियोषितम उपगीयमाणो ललितमस्त्रे क्षणिर्बत्त सौहृदेः स्वलङ्कृतानुलिप्ताङ्गो नृप्ताङ्गो शक्नवं रजाम्बरं यशामहं माणयन्तु माणयन्तु उदित उडुपदारकं मल्लिका कान्तमत्ताली ज्येष्ठकुमुदवायुनः जगदुः सर्वबोधनं मनश्रवणमङ्गलम् दौ कल्पयन्त जगवत् स्वरमण्डलमूर्छितं गोप्यस्तत्गीतमाहन्यमूर्छिता नाविदन्न नृपः रसं दुगुलम् आत्मानं शस्तके सस्यजं ततः एवं विक्रीडितो स्वैरमागायतो सम्प्रमत्तवत् सङ्गचोदिख्यातः धनदानुचरो आप्यगात् तयोर्निरीक्षतः राजस्य तन्नादं प्रमदाचनं प्रोशन्तं कालयामास दिशुदिच्याम् असङ्कितः प्रोशन्तं कालयामास दिशुदिच्याम् असङ्कितः प्रोशन्तं कृष्णरामेधि विलक्ष्य स्वपरिग्रहं यदा खातस्य नः कस्तः प्रादरौ अन्वदावतां मा वैष्टित्यवयारावो सालहस्तौ तरस्विनौ आसेदुस्तं तरसात्वरितं गुह्यकातमं स वीक्ष्य धावनप्राप्तौ कालमृत्युः युवोत्थिजन् विसृज्य स्त्रीजनं वडः प्रात्रवज्जीवितेच्छया तमन्वदावत्तु गोविन्द यत्र तत्सद्धावति जिहिर्षुस्तच्चिरो रत्नं हस्तरक्षस्त्रियो बलः अविदुरैवाप्यत्य सरस्तस्य दुरात्मनः जहार मुष्टिनैवाङ्गः सह चूडामणिमा विभुः सङ्गचूडं निहत्यैवं मणिमादाय भास्वरम् अग्रजाय ददात् प्रीत्या पश्यन्तीनं च योषितां श्री हरे नमः शरणः अभिवाजनस्म गोविन्द गोविन्द ಅಭಿಮಾನ ಯುಗಳ ಗೀತ ಪಡೆಯಲ್ಲ ಅದು ಪಂಚಧರ್ಮ ಸ್ವಾಧ್ಯಾಯ ಶ್ರೀಶುಗೋವಾಚ ವಾಪ್ಯ ಕೃಷ್ಣೇ ವನಂ ಜಾದೆ ತಮಿಳತ್ವದ ಚೇತಸಃ ಕೃಷ್ಣಲೀಲಾ ಪ್ರಹಾಯಂತ್ಯೋ ನಿಂಜುರ್ ದುಃಖೇನ ವಾಸರಾನ್ ಗೋಪ್ಯೋಚೋ वाम बाहुकृत वाम कपोलो वल्गिद ब्रूर अदरर्पित वेणुं कोमलांगुलिभिर आश्रित मार्गं गोप्यैर यदि यत्र मुकुन्तः व्योमयान वनिता सखसित विस्मितस्तदुपदाद्य सलज्जः काममार्गन समर्पित चित्त कष्मलं ययुर अपस्मित निभ्यः हन्त चित्रमबला शृणुतेदं हारहासपुरसिस्थिर विद्युत् तंदसूर्णरयमार्त जनानां नर्मदो यर्हि कूजित वेणुः ग्रन्थशोभितवृषा मृगकावो वेणुवाद्यहृद चेदसारात् तन्ददष्टकबलाततकर्णा नित्रिधा लिखित चित्रमिवासन् बर्हिणस्तबकतादुपलासैर्बत्तमल्ल परिबर्हविडम्बः कर्किचित् सबल आलिस गोपैर्गासमाह्वयति यत्र मुकुन्तः तर्हि भक्ष्णगदय सरिदो वै तत्पदाम्बुजरजो अनिलनीदं हृदयदिर्वयमिवा बहुपुण्या प्रेम वेपित भुजास्तिमिदापः प्रेम वेपित भुजास्तिमिदापः अनुचरे समनुवर्णित वीर्य आदिपुरुष इवाचलबोधि वनचरो गिरितटेषु चरन्तिर्वेणनाह्वयति गासयदाहि वनलतास्तरव आत्मनिविष्टं व्यञ्जयन्त्यैव पुष्पबलाढ्यः प्रणदभार विडभा मधुतारः प्रेम हृष्टधनव सहुजस्म दर्शनीयतिलको वनमाला दिव्यकन्त तुलसी मधुमत्तैः अलिगुलिर् अलकिगीतम् अभिष्टम् आत्रियन् यर्हि सन्दित वेणुः सरसि सारस हंस विहंग चारुगीत हृद चेदस ऐत्येत्य हरिमुपासद देयद चित्त अंतमीलित दृशोतत मौनः सह बल सगवतं स विलास सानुशोषिति मृदो गजदेभ्यः हर्षयन् यर्हि वेणुरवेण जात हर्ष उदरं बदि विस्पम् महदधिक्रमण संगीत चेदा मंत मनुगर्जति मेघः सुहृदमप्यभर्षत्सु मनोभिश्चायया च विदधत् रथपत्रम् विविध गोपचरणेषु विदग्धो वेणुवाद्यवृदानि च शिक्षाः दवसु तत्सदियत् यदाधरबिम्बे तत्तवेणुरणयत् स्वरजादिः सवनसस्तत्तुबुधार्य सुरेश शक्र सर्वपरमेष्टिपुरोगः कवय आणद खन्दरचित्तः कष्मलं जयुर् अनिश्चित तत्त्वः यजपदब्ज तले ध्वजवज्र नीरिजाङ्कुश विचित्रललामैः
रजभव समयन् सुकुरतोदं भस्मदुर्य कदिजीडित वेणुः रजदितेन वयं स विलास वीक्ष्णनार्पित मनोभव वेगः कुजगतिं कवितान पितामह कस्मलेन कबरं वसनं वा मणिधर क्वचिदा गणयन् मालयातयित कन्द तुलस्यः प्रणयिनो अनुचरस्य कथंसे प्रक्षिपन् भुजमहायद यत्र वणिदवेणरववञ्चित चित्त कृष्णमन्वसत कृष्णगृहिण्यः गुणगणार्णम् अनुगत्य हरिण्यो गोपिका इव विमुक्तगृहासः कुन्ततामकृतकौതുकवेषो नोपगोदनवृतो यमुनायां नन्दसूनुरनघे दववत्सु नर्मदप्रणयिनां जहार मन्दवायुरुपवात्यनुकूलं माणयन् मलयजस्पर्शेन वन्दिनस्तमुपदेव घनाये वाद्यगीतबलिभिः परिबभ्रुः वत्सलवचखवां यदगक्रो अन्त्यमानचरणपदिवृत्तिः कृष्णगोदनमुपौह्यो निर्दिनान्ते गीतवेणुर् अणुगेडित कीर्तिः उत्सवं समरुचा पितृषीणाम् उन्नयन् कररजश्चुरितसृक् दित्सयेति सुहृताशिषयेष देविके जडर पूरुडु राजः मदविकुर्नितलोचन ईशन मानद स्वसुहृदं वनमाली मदविकुर्नितलोचन ईशन मानद स्वसुहृदं वनमाली मदरपाण्डु वदनो मृदुकण्डं मण्डयन् कनककुण्डललक्ष्म्या यदुपतिर्तरदराजविहारो यामिनीपतिरिवैष दिनान्ते मुदितवक्त्रमुपयादितुरन्तं मोचयन् भुजकवां दिनतापं शिशुवाच एवं हृदयस्थयो राजन् कृष्णलीलासु गायतिः रेमिरे अहत्सु तच्चित्तस्तन्मनस्का महोदयाः श्रीहरे नमः शर्म शर्म गोविगार्जुनस्म गोविन्द गोविन्द अधशत्रिंशोऽध्यायः शिशुवाच अदतस्यागतो गोष्ठमारिष्टः वृषभासुरः महिं महाकगुत्कायः काम्बयन् कुरभिक्षतां रम्भमाणकरतरां कदं पदाचः विलिगन् महिम उत्तमपुच्छं पवप्राणिः विषाणाक्रेण चोत्तरन् किञ्चित् चक्रुन्मुच्यन् मूत्रयन् स्तप्तलोचनः यस्य निःश्रादिदेनाङ्क निष्ठुरेण गवां गण्टणां पदन्ति कालतो गर्भः शवन्ति स्म मयेन वै निर्विशन्ति गणा यस्य खगुत्य छलसङ्गया तं तीक्ष्णशृङ्गमुत्तीक्ष्य गोप्यः गोपाश्चरत्वसो पशवो दुत्रुवुर्भीदा राजन् सन्त्यज्य गोकुलं कृष्ण सर्वे गोविन्दं शरणं जयुः भगवानपि तत्वीक्षः गोकुलं वयवित्रतं महावैष्ठ्यते विरा आस्वास्यः वृषासुरम् उवाह्वयत् वाबळिः पशुभिर्मन्तः त्रासितः किमसत्तम वडदर्पहाहं दुष्टाणां तत्पितानां दुरात्मनाम् इत्यास्फोट्याच्युतो अरिष्टम थलसप्तेन गोपयन् सकिरंसे भुजाभोगं प्रसाद्यावस्थितो हरिः स्वाप्यवं कवितो अरिष्टः पुरेणावणी मुल्लिघन् उद्यत्पुच्च प्रमन्मेघकृतः कृष्णमुपात्रवत् आकर्ण्यस्तं विषाणाक्रः स्तप्ता शुक्लोचनो अच्युतं कडाक्षिप्यत्रवत्तूर्णम् इन्द्रमुक्तो असनिर्यदा हेत्वः शृङ्गयोस्तम्भ अष्टादश पदानि सह प्रत्यववाह भगवान् गजः प्रतिगजं यतः स्वापवित्तो भगवता पुनरुत्थाय सत्वरः आपदत् स्विन्नसल्पङ्गो निःश्वसन् क्रोधमूर्छितः तमापदं च निगृह्य विशङ्कयोः पदा समक्रम्य निपात्य गोदले निष्पिष्ट्यामास यदा आत्मम्बरं सत्तः विषाणेन जहान स्वापदत् अशोकभ्रमणमूत्र सकृतं संवत्सजन् शिवंश्च पदान् अनवस्थिते क्षणः जहामकृच्छं निर्हृदेर् अदाक्षयं पुष्पैकिरन्तो हरिमीडिरे सुराः एवं खगत्पिनं हत्वा स्तूयमानः स्वचादिभिः विवेशगोष्ठं सबलः गोपिनं नयनोत्सवः हरिष्ठे निखिलेत इत्येष्टेन अद्भुतकर्मणः कंसायादः भगवान् आदौ देवदर्शनः यशोदाया सतां कन्या देवक्य कृष्णमेव च रामं च रोहिणी पुत्रं वसुदेवेन प्युक्तिदा न्यस्तो स्वमित्रे नन्दे वै यां देह पुरुषः हरः निसंज्ञ तत्पोचपतिः कोपात् प्रसिद्धेन्द्रियः निषादम् असिमादत्त वसुदेव जिगांसया
निवारितो नारदेन तत्सदः मृत्युमात्मनः ज्ञात्वा लोकमयैः पाशे प्रपन्तत्सः पार्थः प्रतिगादित्य देवर्षौ कंस आवास्य केशनम् दर्शयामास हन्यदमभवद रामकेशव ततः मुष्टिका चाणूर सलदोषलकादिगान् आमात्यान् हस्तिपांश्चैव समाहूयाः पोचराट् भवः निसंयतां वेदत् वीरचाणूरमुष्टिकाौ नन्दवचैकला साधे सुधा बाणकतुन्दुभेः रामकृष्ण ततो मख्यं मृत्युकल निदर्शितः पद्यमिह सम्प्राप्तो हन्यदं मल्ललीलया मञ्चक्रियन्तमविविधः मल्लरङ्गपरिषदः पौरः जानपदः सर्वे पश्यन्तु स्वैरसंयुगं महामात्रत्वया भक्तरङ्गत्वाद्युपनीयतां त्रिभः कुवलयापीडो जहिदेन ममाखिलो आरोप्यतां धनुर्जागच्छतुर्दश्यां यदा विधि यशसन्तु वसन्वेत्यान् बोधराजाय मीदृशे इत्याज्ञाप्यर्थतन्त्रज्ञ आहूय यदुपुङ्गवं प्रेत्वपन्ना पाणिमा ततः अक्रूरमुवाचः भवदानपदे मह्यं क्रियतां मैत्रमात्रतः नान्यस्तत्त्वः विहिततमः विद्यते भोजविष्णुषु अधस्त्वाम् आश्रितः सौम्यकार्यगौरव साधनम् यदन्त्रविष्णुमाश्रित्य स्वार्थमत्यागमत् विभुः गच्छदन्तव्रजं ततः सुताबाणकुन्दुभेः आसादे ताविहानेन अदेनानय माचरम नष्टकिलमे मृत्युर्देवे वैकुण्ठसंशयः तावानय समं गोपे नन्दात्यः साप्युपायनिः पादयस्य इदानीतो हाडुकल्पेन हस्तिना यदिमुक्तो ततो मल्ले गादयः वैद्युतोपमैः तयोर्निखतयोस्तप्तान् वसुदेव पुरोगमान् तत्पन्तुन् निखनिष्यामि वृष्टिभोजदशार्कगान् अकृशनं च पितरम स्थविरम राज्यकामगम तत्प्रातरम देवगं च ये चान्दे वित्तुषो अमः ततश्चैषा मही पित्र भवित्री नष्टकण्टका जरासन्दमः गुरुर्त्रिविदो दयितसगा जरासन्द मम गुरुः त्रिविदो दयितसगा सम्भरणर्हो बाणहो मय्ये भगवतसोऽप्रथा दैरहं सरभक्षीयान् हत्वा मोक्षे मह्यं गुण्टमान् वेदज्ञात्वा आनयः क्षिप्रं रामकृष्णविहार्पगौ धनुर्मह निरीक्षार्थं द्रष्टुं यदु पुरस्त्रियम् अक्रूरवाच राजन् मनीषितं सत्यक्यदवः स्वावत्यमार्जनं सिद्ध्यासिद्ध्यो अक्रूरवाच राजन् मनीषितं सत्यक्यदव स्वावत्यमार्जनम् अक्रूरवाच राजन् मनीषितं सत्यक्यदव स्वावत्यमार्जनं सिद्ध्यासिद्ध्यो समं कुर्यात् दैवं हि फलसाधनं मनोरथान् हरत्युच्च जनः दैव हतानपि युज्यते हर्षशोकाब्जां तथाप्याज्ञां करोमि दे श्रीशुवाच एवमादिश्य चाक्रुरं मन्दिरश्च विसृज्य सः वैवेशगृहं संसस् तदा क्रूरः स्वमालयम् श्री नमः शर्म गोविंद गोविंद अद शब्द श्रीमद्भागवते महावनपांस संहिते दशमस्कन्धे पूर्वार्थे अक्रूर संप्रेषणं नाम शतविंशत्यध्यायः श्री नमः शर्म गोविंद गोविंद अद सप्तत्रिंशत्यध्यायः श्रीशुवाच केशितु संसप्रहितः कुरैर्महिं महाहयोनिर्जर्यन् मनोजवः सटावतोताप्र विमानसङ्कुलं कुर्वन् बहु केशित भीषित अखिलः विशालनेत्रः विगडस्य होडैरो बृहद्गलः नीलमहाम्बुदोपमः दुराशय कंसहितं चिकित्सुर् रजं च नन्दस्य जगाम कम्पयन् तं त्रासयन्तं भगवान् स्वगोकुलम् अत्यशितिर् बालविघुर्नित अम्बुदम् आत्मानमाजौ मृगयन्तमक्रणि उवाह्वयत् स गणदन् मृगेन्द्रवत् सदं रसं याभिमुखो मुखेन कं पिबन् निवाप्यत्रवत् अत्यमर्षणः जघानपत्यम् अरविन्दलोचनं चण्डजवो दुरत्यः तद्दञ्चयित्वा तम अदोक्षजो वृषा प्रहिक्य दोर्भ्यां परिवित्य वादयोः सावक्त्यमुत्सृज्य धनुर्शतान्तर्हे यदोरकं दक्षसुतो व्यवस्थितः स लब्धसंख्यं पुनरुत्थितो वृषः व्यादाय केशि तरसा आवदत् हरिं स्वाप्यस्य स्पर्त्रे भुजमुत्तरं स्मयन् प्रवेशयामास यदोरकं बिले तन्ता निवेदर्भगवत् भुजस्पृशस्ते केशिनस्तत्तमयः स्पृशो विभेदां बाहोश्च तद्देहगतः महात्मनः यदा आमयः सम्भव्रते अवेक्षितः समेधमानेन स कृष्णबाहुना निरुत्तवायुश्चरणंश्च विक्षिपन् यस्मिन्नगात्रः परिवृत्तलोचनः अपादोल्यण्डं विसृजन्
शिदोव्यसुहं तद्देहत कल्कड़ीका आबलोपमात् दशर अवाकृष्य भुजं महाभुजः अविस्मृतम् अप्यत्न अविस्मृत अयत्न हदारिर् उत्स्मयैः वसुनवर्षे दिविषद्भिर्येडितः दैवशोभसङ्गम्यः भागवत प्रवरो नृपः कृष्णमकृष्टकर्माणम रहस्येद तपाशत कृष्ण कृष्ण अप्रमेय आत्मन योगेश जगदीश्वर वासुदेव अखिलावास सात्पदां प्रबल प्रभुः त्वमात्मः सर्वभूतानां येको ज्योतिर्इवैदसां गूढ़ो गुहाशय साक्षी महापुरुषैश्वरः आत्मना आत्मा स्वयं पूर्व माया ससुचे गुणान् तैरिदं सत्यसङ्कल्पः सृजस्यवसीश्वरः सृजस्यवसीश्वरः सत्वं बोधनम दैत्य प्रमद राक्षसां सृजस्यत् स्यवसीश्वरः सत्वं बोधनम दैव दैत्य प्रमद राक्षसां अवधिनः विनाशाय सेदनं रक्षणाय च दृष्ट्यादेः निगतो दैत्यो लीलयायं हयाकृतिः यस्य हेषित संत्रस्त त्यजन्त्यन्विषा दिवम चाणरमुष्टिकं चैव मल्लाणान्यांश्च अस्तिनं कंसञ्च निखतं लक्ष्ये परस्वावधि ये देविवो अस्यानुसङ्गयवनं मुराणम् अरगस्य च पारिजादापहरणः इन्द्रस्य च पराजयम् उत्वा गम्भीरकल्याणं वीर्यशुल्कादिलक्षणं मृगस्य मोक्षणं पापात् द्वारकायां जगत्पते स्यमन्दकस्य च मणिरादानं सह पार्यः मृदप्रदानं च ब्राह्मणस्य स्पदामतः पौण्डकस्य वदं पश्चात् काशीपुर्याश्च दीवनं तन्दवक्त्रस्य निधनं चैत्यस्य च महाकृतः ज्ञानि चान्यानि बीजानि द्वारकाम् आवसन् भवान् कर्ता द्रक्ष्यामहं दानिः गेयानि कैर्भुवि आदिदे कालरूपस्य शविष्णुरमुष्यद्वै अक्षहीनं रजतं दक्ष्यम् अर्जुनं सारथेः विशुद्धविज्ञानगणं स्वसंस्थया समाप्त सर्वार्थम् अमोघवाञ्छितं स्वदेजसा नित्यनिवृत्तमाया गुणप्रवाहं भगवन्तमेमहि त्वामेश्वरं स्वाश्रयम् आत्ममायः विनिर्मिताशेष विशेषकल्पनं क्रीडात्तम् अत्यात्तं मनुष्यविग्रहं वदास्मि तुर्यं वेदविष्णुसात्पदां श्रीशुकोवाच एवं यदुपदिं कृष्णं भागवत प्रबलो मुनिः प्रणिपत्याप्यानुज्ञातः ययो तद्दर्शनोत्सवः भगवान् अभिकोविन्दं हत्वा केशनमाहवेः पशून् अपालयत् बालिः प्रीतिर्विज सुगावहः एकदात्ते वसन् पालश्चारयन्तो अत्रिसानुषु चक्रुनिलायन चोरबालापदेशतः तत्र सनगतिश्चोराः पालाश्चः गतिसन्नृपः वेषयिताश्च तत्रैके विजक्रुरगुदोपयः मयपुत्र महामायुः व्योमो गोपालवेषदृक् वेषयितान् अपोवाह प्रायश्चोरायुधो बहुन् गिरिदर्जः विलक्षिप्य नीतमहासुरः धीरया शिलया विदते द्वारं चतुपञ्चावशेषितः तस्य तत्कर्म विज्ञाय कृष्ण शरणतः सतां गोपान् लयन्तं चक्रः भृगम हरिरिपौचसा स निजं रोगमास्तायः गिरीन्द्रसदृशं बबले इच्छन् विमुक्तमात्मानं नाशक्नोत् ग्रहणातुरहं तं निगृह्य अच्युतो दौर्भ्यं पादयित्वा महीदलेः पश्यतां दिव्य देवानां पशुमारम् अमारयत् गुहाविधानं निर्मित्य गोपान् निस्सार्य पृच्छतः स्तूयमानः सुरैर्गोभिः रविवेश स्वगोकुलं श्री हरे नमः शरण शरण गोपिकाजनस्म गोविंद गोविंद अदाष्टत्रिंशत्यः श्रीशुकोवाच अकुरभिचतां रात्रिं मधुभुज्याम महामतिः उषित्वा रथमास्ताय प्रायो नन्दगोकुलं गच्छन् पति महाबाहो भगवदम्बुजक्षणे भक्तिं पराम् उपगतः एवमेतत् अचिन्तयत् किं मया चरितं पत्रं किं तत्त्वं परमं तपः किं वादाप्यर्हते यतत्त्वं यत् द्रक्ष्यां यत्य केशवम् अमे दत्त दुर्लभमन्दिः उत्तमश्लोकदर्शनं विषयात्मनो यदा ब्रह्मकीर्तनं श्रोतजन्मनः मैवं मम तपस्यापि स्यादेव अच्युतदर्शनं क्रियमाणः कालनत्या क्वचित्तरदिदर्शनः ममात्यामङ्गलं नष्टम फलवंश्चैव मे पपः यन्नमस्य भगवतः योगित्यय अङ्घ्रि पङ्कजं कंस बधात्याकृत मे अत्यनुकृतं दक्षः अङ्घ्रिपद्मं रहितो अमुना हरेः तदा पदारस्य दुरात्ययं तमः पूर्व अदलत् यन्नखमण्डलत्विषा
यदच्छिदं ब्रह्मवादिभिः स्वरैः क्रिया च देव्या मणिभिः ससात्वतैः वचारणया अनुचरैश्चरद्वने वचारणया अनुचरैश्चरद्वने यद्गोभिगाणम कुचकुङ्कुमाङ्कितं रक्ष्यामि सुकपोलनासिकम स्मितावलोहारुण पञ्चलोचनमहं मुखन्तस्य पुराणघावृतं प्रदक्षिणमे प्रचरन्ति वै मृगाः आप्यत्य विष्णुर्मणिजत्वमेयुषुः भारावताराय भुवो निचर्चया लावण्यताम्नो प्रविदोपलम्पनं मह्यं न स्यात् फलमञ्जसादृशः ये ईक्षिदाहं रहितो आप्यसत्सदो स्वतेजसापस्ततो अवस्ततमोभिताप्रमः स्वतेजसापस्ततमोभिताप्रमः स्वमाया आत्मनः रचितस्तदीक्षयः प्राणाक्षदीभिः सदने स्ववीयते यस्याखिलामेव यस्याखिलामेवभिः सुमङ्गलैर्वाचो मिमिषः गुणकर्मजन्मभिः प्राणन्ति सम्पन्ति वणन्ति वै जगत् यस्तत् विरक्तः सवसोपनागमतः सचावतिन्ह किलः सत्पदान्वये स्वसेदुबालमरवर्य सर्ववत् यशोवदनरजा आस्तेश्वरः गायन्ति देव यदशेषमङ्गलं तं तत्यनोन्नमहतं गतिं कुर्म त्रैलोक्यकान्तं तसिं मन्महोत्सवं परमं तदानं श्रिय ईप्सितास्पदं रक्षय मम सन्नुषसः सुदर्शनः अतावरूढः सवदेशयो प्रदात् प्रदानं पुंसश्चरणं स्वलप्तये धिया धृतं योगिभिराप्त्यहं ध्रुवं नमस्य आप्यं च सगेन मनोगसः आप्यङ्ग्रिमूर्हे परिदस्य मेव बहु शिरस्यादस्यान्निच हस्तपङ्कजं शिरस्यादास्यन्निच हस्तपङ्कजं तत्ताभयं कालभुजङ्गरं हसवत्पेजितानां शरणेशिनां नृणां समर्खनं यत्र निधाय कौशिकस्तदा बलिश्चाप जगत्रयन्त्रतां यत्वा विहारे व्रजयोषितां श्रमं स्पर्शन सौकन्तिकन्त्यपाणुदत्ते न मयि उपैश्य यत्यारिबुद्धिमच्युतः न मयि उपैष्यति आरिबुद्धिमच्युतः कंसस्य दूतप्रहितो अभिविश्वदृक् यो अन्तर्बहिश्चेदस यदधिहितं शतक्षत्यमलेन चक्षुषा अप्यङ्ग्रिमूले अभिहितं कृताञ्जलिं मामीक्षदा सस्मितमात्रया कुदुषा सवत्यपच्चस्त समस्तकिल्बिषः वोडामुदमवीतविषङ्गवोर्जितां सुहृत्तमं न्यादिम् अनन्यदैवतम दर्प्यं बृहत्यां परिरक्षते अदमाम् आत्महि तीर्थिक्रियते तदैव मे वन्दस्य कर्मात्मकवोत्स्वसित्यतः दत्ताङ्गसङ्गम प्रणतं कृताञ्जलिं मां भक्षते अकुल तदेत्युरुषभः तदा वयं जन्मकृतः महीयसा नैवातृषा यो दिगमुष्य जन्म दत्त न तस्य कश्चित् तैदः सुहृत्तमहो न च प्रियो देश्य विवेक्ष्य एव तदा विभक्तं भजते यदा तदा सुहृत्तमं यत्तत्तु वासितो अर्थतः किञ्जकृजो मावणतं यदुत्तमः स्वयं फलस्वच्च गृहीतमञ्जलौ गृहं प्रवेश्याप्त समस्तसत्कृतं संप्रक्ष्यते संसकृतमस्वबन्धुषु शिशुवाच इति संचिन्तयन् कृष्णं स्ववर्गतनया आत्मनिः हृदयेन गोकुलं प्राप्तः सूर्यश्चास्तगिरिं ध्रुव वदने तस्य अखिललोकपालकिरीटचेष्टामल पादरेणुः ततर्स गोष्ठे शिथिकौतुकानि विलक्षितान् यवाङ्कुशागत्यैः तत्क्षणह्लादविवृत्तसत्प्रमः प्रेम्णत्वरोमाशु हलाकुलेक्षणः तदा तावस्कन्त्य स देशवचेष्टतः प्रभोर्अमुन्याङ्घ्रिरजांस्यहो इति देहं प्रदामि यानतो यानतो हित्वा दम्भं बियं सजम सन्देशत्यो हरेर्लिंग दर्शन श्रवणादिभिः ततश्च कृष्णं रामं च व्रजः गोदौ हनुमगदौ पीतनीलाम्बरधरः शरदम्बुर्हेक्षणौ किशोरः श्यामलस्वेदौ श्रीनिकेतौ बृहद्भुजः सुमुखः सुन्दरवरौ बालत्यरदौ विक्रमौ तथ वज्राङ्कुशभोजै चिह्नितैरङ्घ्रिभिर्व्रजन् स्वभयन्तमहात्मानौ अनुक्रोशस्मिते क्षणौ उदारशिरक्रीडः
शक्तिनव वनमालिनौ पुण्यगन्धानुरक्तङ्गः स्नातः विरजवाससौ प्रधानपुरुषावाद्यौ जगत्थेदु जगत्पति अवधूर्णो जगत्सत्य स्वांसनः परके शुभं यशो विधिविरः राजन कुर्बाणः प्रभया स्वयः यदा मार्गतः शैलः लोप्यश्च कनकाचितः रदात्वर्णम् अवप्लुत्य स्वकुरुरे स्नेहविह्वलः पपाद शरणो वन्ते दण्डवत् रामकृष्णयोः भगवतशनाह्लाद बाष्पर्याकुलेक्षणः पुलकाचिताङ्क औत्कण्ठ्यात् स्वाख्याने नाशगद्ने भगवंस्तम् अभिप्रेत्य तदाङ्गाङ्कितपाणिना हरिरेवे अप्युपाकृष्ट्यः प्रीतः प्रणतवत्सलः भवदर्शनश्च प्रणतमुपगुह्य महात्मनः गृहीत्वः पाणिना पाणिः अनयन्त् साणुजो गृहम् पृष्ट्वाद स्वागतं तस्मै विवेत्य च पदासनं प्रक्षाल्य विधिवत् पादो मधुपर्कार्खणम् आहरत् निवेद्यगां चादितयः संवाह्य शान्तमात्रतः अन्नं बहुगुणं मेद्यं सत्तयोबाह उपाहरत् विभुः तस्मै भुक्तपदे कृत्य रामः परमधर्मवित् मुखवासिर्गन्धमाल्यैः परां प्रीतिं यतत् पुनः अप्रच्य सत्कृतं नन्तः कथंस्तरणगृहे कंसे जीवदिदासर्षः सौणबाला इवावयः यावदित् स्वसुस्तोहन् स्वसन्त्यः असुतृपुखलः किं न स्वित्तत् प्रजानम्बः कुशलं विमृशामहे यत्तं सुन्दरतया वाचा नन्तेन सुसपाजितः अक्रूरपरिपृष्टेन जहावत्वपरिश्रमम् श्री हरिनव शरण गोविंद गोविंद। சரி படிக்கலாம். தேவையில்லை கம்சாதத்தோட பூர்த்தி பண்ணிடலான்னு பார்க்குறேன். இப்போ அப்புறம் படிக்கலாம். அதே கூட சத்வாம்சாத்தியாயः श्रीसुवाच सुखोविष्टपद्यङ्के रामकृष्णोरुमानिनः मानितः देवे मनोरथं सर्पाणं पदिः यान् स चकारः किमलप्त्यं भगवतिः प्रसन्न श्रीनिकेतने तदापि तत्प्रहराजन्न हि वाञ्छन्ति किञ्चनः सायन्तनाशनं कृतः भगवान् देवकी सदः सर्वोच्चवृत्तं कंसस्य प्रप्रच्छान् यश्चिकीर्षितं श्रीभगवानुवाच दादा संज्ञागतः कश्चित् स्वागतमपत्रमस्तु वः अभि स्वस्नादिबन्तूनाम् अणवीवम् अनामयं किं नः कुशलं पृच्छः एदमानः कुलामये कंसे मादुलनान्यङ्ग स्मानं नस्तत्तु प्रजासु च अहो अस्मत् अबुद्भुरिः पितृर्वचनमार्जयोः यत् हेतुपुत्रमरणं यथोर्बन्तलं तयोः दृष्ट्यात्य दर्शनं स्वानं मह्यं वः सौम्यकाङ्क्षितं तज्जातं वेदं ततः तवागमनकारणं श्रीशुकोवाच भ्रष्ट भगवता सर्वं वर्णयामास समाधवः हैराणपन्तो यदशो वसुदेव वदोद्यमं यत् सन्देशो यदत्तं वः दूत सम्प्रेषित स्वयं यदुक्तं नरदेवनास्य स्वजन्म आणगतुन्दुभेः श्रुत्वा कुरुर्वचः कृष्णो बलश्च हरवीरः प्रहस्य नन्दप्रथमं रक्तादिष्टं विजग्नदुः भवान् समाधिशत्तु स्वाभिः कृक्ष्यतां सर्वगोरसः वायनानि कृष्णित्वं युज्यन्तं सकडानि च यास्यामः स्वमधुपुरीं दास्यामः नृपदे रसान् रक्ष्यामः महत्पर्व यान्ति जानपदाः किल एवम् आघोषयत् शतः नन्दगोपः स्वगोकुले गोप्यस्तास्तत्तुपश्यत्य बभूवुः
बभूर्व्यथिता पुष्पशम राम कृष्ण पुरीं नेतमक्रूरम गजमागतम काश्चित् तर्कदहृत्तावस् स्वासम्लानं मगर्षयः काश्चित् तत्कृत तापस् तापस्वासम्लन तापस्वासम्लानं मगर्षयः संसत् दुगलवलयकेश ग्रन्थ्यंश्च काश्चन अन्यस्य तदनुत्यान निवृत्ता शेषवृत्तयः नाम्य जानन्निमं लोकम् आत्मलोकम् कदा एव स्मरन्त्यश्चापरः सौरेन् अनुरागस्मितेरिदः यदि स्पृशश्चित्रपदाः किरिः सम्मुखो श्रेयः पदिं सुललितां चेष्टां स्निग्धः सावलोकनं स्वगापहानि मर्मरिः प्रोक्तां चरितानि च चिन्तयन्त्यो मुखं तस्य भेदः विरहकातरः समेध सङ्कसः प्रोचिर् अश्रुमुख्य अच्युताश्रयाः वोप्योजुः अहो अहो विदतस्तव वोप्योजुः अहो विदतस्तव न क्वचित् दयः संयोज्य मैत्रिणः प्रणयेन देहिनः तां चाकृतात्तान् वियुनक्ष्यवर्तकं विक्रीडितं ते अल्पकचेष्टितं यदा यस्त्वं प्रदर्श्यासितं कुन्दलाव्रतं मुखन्तवक्त्रं सुखकपोलमुन्नतं शोकापन्नोदस्मितलेशसुन्दरं शोकापन्नोदस्मितलेशसुन्दरं हरोषि पारोक्ष्यम् असाधु देकृतं कुलस्त्वम् अक्रूर समाख्यया स्म न चक्षुषि तत्त्वं हरसे बदाज्ञवत् येनैक देश अखिल सर्गसौष्ठवं तदीयम् अत्राक्ष्म वयं मदत्वशः न नन्दसूनो क्षणभङ्गसौहृदः समीक्षते नः स्वकृता दुरावद विहाय गेहान् स्वजनान् सुतान् पदींस्तद्दास्यं मत्वोपगता नवप्रियः सुखं प्रभत रजनीयमाशिषः सत्य बभूवुः पुरयोषितं ध्रुवम् या सम्प्रविष्टस्य मुखं रजस्पतिः पास्यन्त्यापाङ्गोत्कलितस्मिता सपम् आसा मुखं मधुमञ्चिव भाषिते गृहीतचित्तः परमाणुमानस्प्यपि कथं पुनन्न प्रतियास्यते अबलाः ग्राम्यः सलज्जस्मित विप्रमे ब्रह्मण्य सद्य ध्रुवं तत्र दृशो भविष्यते दासर्कभोजान्तक वृष्टिसात्वताम् महोत्सव श्रीरमणम गुणास्पदं द्रक्ष्यन्ति ये चात्मनि देवकी सुतं मैदत्वतस्य अगुणस्य नाम भूत अक्रूर मैदस्थितस्य अगुणस्य नाम भूत अक्रूर इत्येतदीव दारुणः सो असो अनास्पास्य सुदुःखितं जनम प्रियात् प्रियं नेष्यते पारमत्पणः अनत्रदीर्येष समास्थितो रथं तमन्विमि च त्वरयन्ति धर्मतः गोप अणोभिः स्थविररुपेक्षितं दैवं च दानो अत्यः प्रतिकूलमीहते निवारयामः समुपेत्य माधवं किं न अगरिष्यन् कुलवृत्तबान्धवः मुखन्तं सन्गन् निमिषात् दुस्त्यजात् दैवेन विध्वंसित दीनचेतसां यस्यानुराः ललित स्मितबल्गुमन्त्र लीलाबलोक परिरम्भण रासगोष्ठ्यां नीतास्पन्नः क्षणमिव क्षणदा विनातं गोप्य कदं नु अदितरेम तमो नुरन्तं ये अक्ष्णशयः व्रजमानन्तं सख हरिदोः गोपे विषण्ण कुलदचुरितालकसक् येन खनन स्मितकटाक्ष निरीक्षणेन चित्तं शृणोत्यामुमृते नु कथं भवेम श्रीशुगोवाच एवं ब्रह्माण विरहा दुराक्पुषं अजस्रिय कृष्ण विषक्तमानसः वसुच लज्जं रुदुः सुस्वरं गोविन्द तामोदर माधव इति गोविन्द तामोदर माधवेति गोविन्द तामोदर माधवेति श्रीणाम् एवं इदं तेनां बोधिते सवितर्यत अक्रूरश्चोदयामास कृतमैत्राधिको रथं त्ववस्तम् अन्वसञ्चन्त रन्धतः सकटिस्ततः आदौ युवायनं ब्रोधिः कुम्भणको रस सम्प्रदान् क्वाप्यश्चतयितुं कृष्णमानुव्रज्य अनुरञ्चिताः प्रत्यादेशं भगवतः काङ्क्षन्त्यश्चावदस्तिरे तास्ततः तप्यतिर्वीक्ष्य स्वप्रस्थाने यदुत्तमः सान्त्वयामास सप्रेमिर्आयास्य इति दौत्यकैः यावदालक्ष्यते कैतुर्यापत्रेण ततस्य च अनुप्रस्तापितात्मानो लैक्यानीवोपलक्षिताः ता निरासा वेदेव वृद्धिर्वोविन्त विनिकर्तने विशोघा अहनि निन्द्यर्गायन्त्यः प्रियचेष्टितम् भगवानपि सम्प्राप्तः रामाक्रूरयोधो
नभः हृदयः वायुवेगेन कालिन्तिमहनाशिनीं तत्र स्पृश्य पाणियं विद्वा मृष्टं मणिप्रभं वक्षषण्डम् उपवृद्धः सरामहो रथमाविशत् अकुरस्तौ उभामन्त्र्य निवेश्य हृदय बर्हि कालिन्त्य हृदमागत्य स्नानं विधिवताचरत् निभज तस्मिन् शरीरे जवन ब्रह्म सनातनम दावेव ततश्च अकुरो रामकृष्णं समन्वितौ दौरतस्थः कलमिह सुधावाणकुतन्तुभिः तर्हिस्वित् स्यन्तनेर्नस्त इत्यन्वच्य यशष्टसः अत्रापिच्च यदा पूर्वम् आसीनौ पुनरेव सा यमञ्चत् दर्शनं जन्महे वृषा किं सलिलैतयोः भूयस्तत्रापि स्व अत्राक्षित् स्तूयमाणम् अहीश्वरं चित्तचारणकन्दर्वे चित्तचारणसन्दर्वे असुरैर्नतकन्तरैः सघर्ष शिरसं देवं सघर्षगपणमौलिनं नीलाम्बरं रसश्वेदं शुङ्कैः स्वेदमिव स्थितं तत्सङ्गे गणश्यामं पीतकौसल्यवाससं पुरुषं चतुर्भुजं शान्तं पद्मपत्रान्वेक्षणं चारुप्रसन्नवदनं चारुहासनिरीक्षणं सुप्रन्नसं चारुगन्नं सुगौबोळ अरुणाधरं प्रलम्बप्रीवरभुजं तुङ्गस्वरस्थलश्रियं कम्पखण्डं निम्ननाभिं बलिमत्ते पल्लवोदरम बृहत्कडिदड श्रोणि करभरत्वयान्वितम चारुजानयुगम चारुजङ्गायुगल संयुतम तुङ्गकुल्प अरुणा नग राधदीदिभिर्व्रतम अंगुष्ट तलिर्विडसत् पादपङ्कजम सुमहाक मणिव्रात किरीटखड्गाङ्गदिः खडिसूत्र ब्रह्मसूत्र हारनूपुर गुण्डलिः प्राजमानं पद्मकरं संगचक्र कथाधरं श्रीवत्सवक्षसं प्राजत् कौस्तुभं वाणमालिनं सुनन्तनन्तप्रमुखैः पार्षदिः सनकादिभिः सुरेश ब्रह्मरुत्रात्यैः नवभिश्च कुजोत्तमैः प्रह्लादनार्द वसुप्रमुखैर्बहवबाहुदोत्तमैः स्तूयमानं पृथक्भावेन वचभिरमलात्मभिः श्रिया पुष्ट्या गिरा कान्त्या कृत्या दृष्ट्यलयोर्जया विद्यया शक्त्या मायया च निषेविदम् वैलभ्य सुप्रसंप्रीतः भक्त्या परमया युतः दृश्य धनुरुहो भाव परिक्लिन्न आत्मलोचनः गिरा तत्कलया स्तौषित् सत्तमालं च सात्पतः प्रणम्य मोत्नावहितः कृताञ्जलि पुरस्रणैः श्रीहरेः शर्मः जीवनस्मरण गोविन्द गोविन्द अदसत्त्वानुसत्ययः अकुरुवाच अतस्म्यहं त्वाखिलहेतुहेदं नारायणं पुरुषम् आत्यमव्ययं यन्नाभिजातात् अरविन्द घोषात् ब्रह्म अविरासित यदयेष लोकः पुस्तोय भक्तिः महान् अचादिर्मण इन्द्रियाणि सर्वेन्द्रियार्थः प्रभुताश्च सर्वे ये हेदवस्ते जगतो अङ्गभूताः नैते स्वरूपं रुद्रात्मनस्ते अजादयो अनात्मतया गृहीताः अजो अणुबद्धः स गुणैरचायः गुणात् परं वेद नदे स्वरूपम् अदे स्वरूपम् त्वां योगिनां यशन्त्यत्त महापुरुषमेश्वरं सात्यात्मं साधिभूतं च साधिदैवं च सात्यात्मं साधिभूतं च साधिदैवं च सातपः प्रया च विद्यया केचित् त्वां बहि वैदानिका तुजः यजन्ते वेदयक्षे नानारूप अमराख्या एकत्वाखिलकर्मणिः समम कथः ज्ञानयज्ञेन भजन्ते ज्ञानविग्रहम् अन्य च संस्कृतात्मानो विधिनाभिहितेन दे यशन्ति तन्मायास्त्वं वै बहुमूर्त्येकमूर्तिकं तां येवान्ये शिवोक्तेन मार्गेण शिवरूपिणं बह्वाचार्य विभेदेन भगवन् समुपासते सर्व एव यशन्ति त्वं सर्वदेव महेश्वरं ये अप्यान्य देवता भक्ता यद्यप्यान्य दिय प्रभुः यदात्र प्रभवः नद्य पर्जन्य पूरिता प्रभो यशन्ति सर्वदा सिन्धुं तत्त्वं कदयो अन्ततः सत्वरजस्तम इति भगवत प्रकृति गुणः देश हि प्राकृता देश प्रोदा अब्रह्मस्थावरादयः तभ्यं नमस्ते अष्टाभिषक्त दृष्टिः सर्वात्मने सर्वदीयं च साक्षिणे गुणप्रवाहो अयम् अविद्यया कृतः प्रवर्तते देवनृतिर्यहात्मसु अग्निमुखं ते
आवणिर आंग्री रीक्षणम सौजो नभो नाभिरदो दशश्रुतिः त्योकम सुरेन्द्रस्तव बाहवो अर्णवः कुक्षिर्मरुत् प्राणबलं प्रकल्पितम प्रामाणि वृक्षौषधयः शिरोरुह मेघ परस्यास्ति नहानि देयत्रयः निमेषणं रात्र्याहनि प्रजापतिर्मेत्रस्तु वृष्टिस्तव वीर्यमिष्यते तयि अव्ययात्मन् पुरुषे प्रकल्पितः लोहा सबालः बहुजीव संकुलः यदा जले सञ्चिहते जलो गसो अप्युतं परे वह वशगा मनोमये यानि रूपाणि क्रीडनात्तम विवर्षिहि तैरामृष्टसुच लोका मुदा गायन्ते ते यशः नम कारणमत्स्याय प्रलयाप्तिचराय च हयशिष्णे नमस्तुभ्य मधुखैडव मृत्यवे अहोपाराय बृहते नमो मन्तरधारिणे शित्युत्तार विहाराय नमः सुगरमूर्तये नमस्ते अद्भुत सिंहाय साधुलोक भयावह वामनाय नमस्तुभ्यं ग्रांत त्रिभुवनाय च नमः प्रगुणां पदये तृप्तशत्र वनश्चिते नमस्ते रघुवर्याय रावणंदकराय च नमस्ते रघुवर्याय रावणंदकराय च नमस्ते रघुवर्याय रावणंदकराय च जय जानकांत स्वामी जय राम राम। नमस्ते वासुदेवाय नमः संकर्षणाय च प्रत्युम्नाय नमस्ते रघुवर्याय रावणंदकराय च नमस्ते वासुदेवाय नमः संकर्षणाय च प्रत्युम्नाय अनिरुद्धाय सात्वतां पदये नमः नमो बुद्धाय सुत्ताय दैत्यदानव मोहिने च प्राय क्षत्रहन्त्रे नमस्ते कल्गिरूपिणे भगवन् जीवलोहो यम मोहितस्तव मायः अहं ममेत्य असद्ग्राहो ब्राह्म्यते कर्मवत्पसु अहं चात्मात्मजाकार तारात्तस्पर जनादिषु भ्रममे स्वप्नकल्पेषु मूढः सत्यधिया विभो अनित्यानात्मदुर्गेषु विपर्जयं मदिर्ह्यहं तन्तरामस्तमो विष्टो न जाने आत्मनप्रियं यदा बुधो जलं हित्वा प्रदिच्छन्नं तदुद्भवैः आप्येते मृगदृष्टां वै तत्त्वाहम परामुखः नोत्सखम कृपनिधिः कामकर्म हदम मनः त्वं प्रमादिभिश्चाक्षैर्ह्रियमाणं यतस्ततः सोऽहं दवाङ्ग्र्य अवगतः अस्मि सदां रुद्रावं तच्चाप्यहं भवदनुग्रह ईशमन्ये पुंस भवेत् यस्य संसरण अववर्गं त्वयि अब्जनाभ सदुपासनया मदि स्यात् मम विज्ञानमात्राय सर्वप्रत्यये हेदवे पुरुषेश प्रधानाय ब्रह्मणे अनन्तशक्तये नमस्ते वासुदेवाय सर्वबोधक्षयाय च ऋषिकेश नमस्तुभ्यं प्रपन्नं पाहि मां प्रभो श्री हरे नमः। श्रीमद्भागवते महापुराणे संहितायां प्रथमस्कन्धे पूर्वार्थे अक्रूरस्तुति नाम चत्वारिंशत्यः शरणं गोविंद गोविंद। जय जानकांत स्वामी जय जय राम राम। अदेक चत्वारिंशत्यः श्रीशुकोवाच स्तवदस्तस्य भगवान् दर्शयित्वा जले बभुः भूय समाहरत् कृष्णो नडो नाट्यमिवात्मनः स्वभिः चान्तर्हितं वीक्ष्य जलादुन्मज्य सत्वरः कृत्वा चावश्यकं सर्वं विस्मितः रथमागमत् तमपृच्छत् ऋषिकेश किं देहे दृष्टमिहात्पुतं होमवेदितो एव तदा त्वां रक्षयामहे। अग्रोवाच अद्भुतानि हि यावन्ति होमवेदि वा जलेः त्वयि विश्वात्मके तानि किं मे अदृष्टं विपश्यतः यत्र अद्भुतानि सर्वाणि होमवेदि वा जलेः तं त्वानुपश्यतो ब्रह्मन् किं मे दृष्टमिहात्पुतम् इत्युक्तः चोदयामास चन्तनं कान्तिनीसतः मदनामणयत् रामं कृष्णं चैव दिनात्यये मार्गे ग्रामजना राजस्तत्र तत्रोपसङ्गतः वसुदेव सदोपेक्षः प्रप्रीत दृष्टिं न चाददुः तावत् भुजौ गसस्तत्र नन्दगोपादयो कृतः पुरववनमासत्य प्रदीक्षन्त अवदस्तिरे तान् समेत्याह भगवान् अक्रूरं जगदीश्वरः गृहीत्वा पाणिं प्रश्रितं प्रहसन्निव भगवान् प्रविशतामग्रे सहायान पुरीं गृहम् अयं तिहावमुच्चाद तद् द्रक्ष्यामहे पुरीम्। अक्रूवाच नाहं भवत्यां रहितः प्रवेक्ष्ये मधुरां प्रभो त्यक्तुं नार्हसि मां नाद भक्तुं ते भक्तवत्सल आगच्छ वा याम गेहन्नः सनातन् गुरुवदक्षजः सह क्रजः सगोपर्हे सुहृदिश्च सुहृत्तमः पुनिः पादरजसा गृहान् नो गृहमेदिनां यच्चौचेन अनुतृप्यन्ते यत्र साक्ष्णयः सुदासुरः अवनिजाङ्ग्री युगलम् आशिश्लोक्यो बलिर्महान् ऐश्वर्यमदलं देवे गतिं चैकान्तिनां दुया आवस्ते अङ्ग्रि अवने जन्यस्त्रीलोकान् चचयो अबुनन्
सरसा तत्तया सर्वः सौर्यादा सकलात्मजाः देव देव जगन्नाथ पुण्य श्रवण कीर्तन यदुत्तम श्लोक नारायण नमस्तुते श्री भगवाच आयास्य भवद गेहम् अहम आर्यम समन्वितः यद चक्रः दृढम सत्तः विदृश्य सुहृत्प्रियम सुह्यत सुहृत सुह्यत सुह्यत प्रियम श्रीवाच वक्त भगवता स्वाक्रोरः प्रवणा इव प्रियम प्रविष्ट कंसाय कर्मा वेत्य गृहं ययम् अदा अबराह्ने भगवान कृष्णः संघर्षणान्वितः बदरं प्राविशत् गोभिर् चित्रुक्षुः परिवारितः ततस्सतं स्फाटिकतुङ्गगोपुरः द्वारं बृहत् हेम कपाटतोरणं ताम्रारगोष्ठमं परिगादुरासदाम् उद्यानरम्योपवनोपशोभितं सवर्ण शृङ्गाडक हर्म्यनिष्कुरैः श्रेणी सभाभिर्भवनिरुपस्कृतां वैदिकवज्र अमल नीलवित्रमैर मुक्ता हरिभिर् बलभीषु भेदेषु जुष्टेषु जालं मकरन्त्रकृत्रिमेषु आविष्टभारावत बर्हिनादिदाम् संशक्तरत्यापनं मार्गचत्वरां सकीर्णमाल्य अंगुरराजतण्डुलाम् आपूर्णकुम्भिर् तदिचन्दनोक्षितिः प्रसूनदीपावलिभिः सबल्लभिः सवृन्दरम्भाक्रमुकैः सकेदभिः स्वलङ्कृतत्वारगृहाम सपट्टिकैः तां सम्प्रविष्टौ वसुदेवनन्तनौ मृदौ वयस्य नरदेव पद्मना दष्टं समयस्त्वरिता पुरस्त्रियोः हर्म्याणि चैवारुरुहुर्नृपोत्सुकाः हास्यत्ते विभर्जत् तद वस्त्रभूषणः विस्मृत्य शैगं युगलेष्पदापराः हृदैकपत्रश्रवणैर्नूपुराः नङ्क्त्वा तृतीयं त्ववराश्च लोचनम् अस्नन्ते यगस्तदा अदवास्य गोदोत्सवः अभ्यज्यमानः हृदोपमञ्चनाः स्वपत्न्य उत्थाय निशम्य निस्पणं प्रभायन्त्यो अल्पम् अबोक्ष्य मातरः मनांसि तासम् अरविन्दलोचनः प्रकल्पलीला असिदावलोकनैः जहार मत्ततिर पुरदेन्द्र विक्रमः दृशां तदच्छ्रीरमण आत्मनोत्सवं दृष्ट्वा मुहुत्सुदम् अणुत्रदचेतसस्तमं तत्प्रेक्षणोत्स्फितं सुदक्षिणं लप्तमाणाः आनन्दमूर्तिम् उपगुह्यं वृषा आत्मलप्तम शिष्यत्वचो जहुर् अनन्तम् आर्यन्तमादिम आसत शिखरारूढः प्रत्युत्पुल्लमुखाम्बुजः अभ्यवर्षन् सौमनस्यः प्रमदः बालकेशवं रक्षतः सोदपात्रः षड्गन्धर् तावनर्चुः प्रमुदितास्तत्र तुजादयः वोचो पौरः अहो गोप्यस्ततप किमाचरन् जबहत् या हेदावन् अनुपश्यन्ति नरलोहमहोत्सवः रजगम कश्चिदायान्तम सङ्गघारमं कदा कृशः दृष्ट्वा याचते वासांसि दौदान्यत्युत्तमानि च दह्यावयो समुचितान्यङ्गवासांसि चार्हदोः भविष्यति परं श्रेयो तादस्ते नात्र संशयः स याचितो भगवतः परिपूर्णेन सर्वतः साक्षेपं ऋषितप्राह मृत्यो राज्ञा सुधर्मतः ईदृशान्येव वासांसि नित्यं गिरिवनेश्वरः परिदत्त किमत्वृत्ता राजद्रव्यान् अभिप्सद यादासु बालिशाद्वयं प्रात्यं यदि जिजीविषा पतन्ति लुम्पन्ति तत्तृप्तं राजकुलानिवहे एवं विगत्तमानस्य कुपितो दैवज्ञसिद्धः रजकस्य कराग्रेण शरः खायात् अबाधयत् दास्यान् जीविनः सर्वे वासः कोशान् विसर्जवैः दुत्रवः सर्वदा मार्गमासंसि चक्रुहे अच्युतः वसित्वा आत्मप्रिये वस्त्रे कृष्णसङ्घर्षणस्तदा शेषान् यादत् कोऽपिप्यः विसर्जय भुवि कानिचित् अधस्तु वायः प्रीतस्त्वयर्वेषम् अकल्पयत् विचित्रवर्णश्चैलयै आकल्पैरनुरूपतः नानालक्षणवेषप्यां कृष्णराम विरजितः स्वलङ्कृतौ बालगजः पर्विणीव सितेतरौ तस्य प्रसन्न भगवान् प्रादात् सारूप्यमात्मनः स्वयं च परमं लोके बलिस्पर्य स्मृतीन्द्रियम् तदसुतां न भवनः मालाकारस्य रक्मधुः तदृष्ट्वा स समुत्थाय ननाम सरसा भुवि तयोरासनम् आनीय पाद्यं च हर्षणादिभिः पूजां चानुकयोश्चक्रे
शक्तांबूल शक्तांबूल अनुलेपणिः प्राहण सात्तकं जन्मः पावेदं च कुलं प्रभः पितृदेवशयो मह्यं दुष्ट दुष्टाशागमनेन भवां भवन्त किल विश्वस्य जगतः कारणं परम् अवतीर्णाभिहांसेन क्षेमाय च भवाय च न हि वाम विषमा दृष्टिः सुहृद्जगदात्मनोः समय सर्वभूतेषु पर्यन्तपचितोरपि तावदाज्ञापयदम नृत्यं किमहं करवाणि वां हंस अत्यनुग्रहो दोष्येष भवद्भिर्यन्नियुज्यते इत्यभिप्रेत्य राजन्तः सुतामः प्रीतमानसः शस्त्रे सुकन्तैः सुकुसुमैः माला विरचिता ततौ ताभिः स्वलङ्कृतौ प्रीतौ कृष्णरामो सखानुगो प्रणदाय प्रपन्नाय तदुर्वरदौ वरान् स्वाभिः बवरे चाचलं भक्तिं तस्मिन् एव अखिलात्मनि तद्भक्तस्य च सौहार्दं बोधस्य च तयां पराम इति तस्मै वरं दत्त्वा श्रियं चान्वयं वर्तिनीं वरमायुर्यशकान्तिं यज्जगाम सखाकृजः श्रीहरि नमः शर्म शर्म गोपिका स्मरण गोविंद गोविंद आदत्ते चत्वारिंशत्ययः श्रीघोष आदव्रजन् राजपदेन माधवः स्त्रियं गृहीताङ्गविलेपं भाजनां विलोक्य गुब्जां युवतिं वराणां पप्रचयान्तिं प्रहसन् रसप्रदः आत्मं वरर्वेदतु हानुलेपनं हास्याङ्कने वा कथयस्पर्म साधनः दह्यावयोरङ्ग विलेपमुत्तमे शय्यस्थलस्ते तदस्ते रचिरात् भविष्यति शैलेन्द्री उवाच दास्म्यहं सुन्दरकंससम्मदा श्रीविक्रनाम शनुलेप कर्मणि मद्भाविदम्बोज पदेरधिप्रियं विना युवं को अन्यदमस्तदर्हति रूपपेशलमादुर्य असितालाभ विवीक्षितिः दर्शितात्मा ततो सान्द्रम् उभयोरनुलेपनम् ततस्तावङ्गराघेन स्ववर्णेतर सोऽपिना संप्राप्त परभागिनः सुसुपादे अनुरञ्चितः प्रसन्न भगवान् कुब्जाम त्रिविक्रम रुचिराणाम रज्वीं कर्तुमनश्चक्र दर्शकेन दर्शने फलम् पत्यम् आक्रम्य प्रपदेः त्वयि अङ्गुल्युत्तान पाणिना प्रकृत्य चुभुगे आत्यात्मम् उदनीनं मदच्युतः सा तदर्जु समानाङ्गी बृहत्श्रोणी वयोतरा मुकुन्दस्पर्शनात् सत्य बभूवः प्रमुतोत्तमा ततः रूपगुणौदार्य संपन्न प्राह केशवम् उत्तरीयान्तम् आकृष्य स्मयन्ति जातहर्षयः ये हि वीरगृहं यामोन्नत्वं त्यक्तुमिहोत्सहे त्वयन्मदित चित्तायः प्रसीद पुरुषर्षभः एवं श्रिया याच्यमानः कृष्णो रामस्य पश्यतः मुखं वीक्ष्य अनुगानं च प्रहसंस्थाम् उवाचः येष्यामि ते गृहं सुप्रुः पुंसामादि विकर्षणम् साधितात् अग्रहाणं नः पान्तानं त्वं परायणम् वशिष्ठमात्या मान्यदां रजन्मार्गः वणिक्पदेः अणोपायन ताम्बूलः सद्गन्धः सकृज अर्चितः तद्दर्शन स्मरक्षोभात् आत्मानं नाविदन्नश्रयः प्रशस्तवास कपरं पलयालेख्यमूर्तयः तदा पौराणप्रच्यमाणोः धनुषः स्थानमर्चितः अस्मिन् प्रविष्ट तदृशे तनुरैन्द्रम् इवात्पुतं पुरुषैर्बहिर्गुप्तम् अर्चितं परमर्तिमत् वार्यमाणो रविः कृष्णप्रसख्य धनुरादते करुणवामेन सलिलं उत्सृतं सज्जं च कृत्वा निमिषेण पश्यतां नृणां विभर्ष्य प्रभवञ्च मत्यदोः यथेक्षदण्डं मदगर्युरुक्रमः तनुषभज्यमानस्य शब्दकं रोदसी दिशः पूरयामासयं सत्त्वा कंसस्त्रासम् अवगमत् तत्क्षण सानुचरः कुपितः आदतायिनः गृहीतुकाम आववृहृह्यदं पत्यतामिति आददानद्रविप्रायान् विलोक्यः बलकेशव कृतौ धन्वण आदायः सकलः तांश्च जग्नतुः बलं च कंसप्रहितः हतः सालं मुखात्ततः निष्काम्य चेरुदुर्हृष्टौ निरीक्ष्य परसम्पदः तयस्तत्पुदं तेजन्निशाम्यः परवासिनः तेजः प्राकल्प्यं रूपं च मेणिरे विबुधोत्तमं वयोर्वसरितः स्वैरम् आदित्यो अस्तं उभयिवान् कृष्णरामव्रतौ गवः पुराश्चकडमेदुः गोप्य मुहन्तविगमहे विरहातुराया आशा सदा शिशरुतः मधुपूज्य भुवन् संवसितं पुरुषभूषण गातुलक्ष्मीं हितधराणनु परितश्चकमे अयनं श्रीः अवनिक्ताङ्ग्रियुगलव मुक्तः क्षीरोपसेचनम् ओषधस्तम सुखं रात्रिं ज्ञातः कंसचिकीर्षितं
हंसस्तु धनुषो भङ्गं दक्षिणां स्वपरस्य च पदं न संज्ञ गोविन्द राम विक्रीडितं परम एक प्रचा करो वेदः दुर्निमित्तानि दुर्मतिः बहुन्यचष्टोपयदा नृत्य दौत्यकराणि च आदर्शनं सरसः प्रतिरूपे च सत्यपि असत्यपि तृतीय च त्रैरूप्यं ज्योतिषां ततः चित्रप्रदीत छायायां प्राणघोषाणुपश्रुतिः स्वर्णप्रदीतिर्वृक्षेषु स्वपादानमदर्शनं स्वपदानामदर्शनं स्वप्ने प्रेत परिष्वङ्गः स्वरयानं विषादनं यायन्नलदमाल्येकस्तैलाप्यक्तो दिगम्बरः अन्यानि चेत्तं भूतानि हि स्वप्नजागरितानि च पश्यन् मरणसन्धस्तः नित्यं लेव न चिन्तयः योष्टायां निशि गौरव्य सूर्यचात्य समुत्थिते कारयामास वैकंसः मल्लक्रीडा महोत्सवम् आणच्चोत्पुरुषारङ्गम दुर्जभेर्यश्च जक्ष्यते मंचालंकृता शक्तिः पदाचैरदोषधोरणिः देशगोपौरः जानपतः ब्रह्मक्षत्र पुरोगमः यदोपजोषं देविषु राजानश्च कृतासनः कंसपरिवृतः अमात्यः राजमञ्च उपाविशत् मण्डलस्वरमत्यस्तः हृदयेन यदु यदः वाद्यमानेषु सूर्येषु मल्लतालोत्तरेषु च मल्लस्वलंकृता दुप्ता सौभात्यायः समाविशन् चाणुरमुष्टिककोडः षडस्तोषल एव च त आसेतुर्भवस्थानं वल्गवाद्य बृहत्स्पर्शितः नन्दगोपादयो गोप वज्राज समाहुतः निवेदितो वायनास्ते एकस्मिन् मञ्च आविशत् श्यालेन वशं शमः गोविन्द गोविन्द अदते चत्वारिंशत्यः शिशुवच अदकृष्णस्य रामस्य कथशौचौ परन्तव मल्लदुन्दुभि निर्घोषं श्रुत्वा दृष्टुमुपयुधुः रङ्गद्वारं समासाद्य तस्मिन्नाहम् अवस्थितम् आवश्यन कवलयापीडं कृष्णो अम्बष्टभो प्रचोदितं मत्वा परिगरम सौरिः समुख्यः कुलिलालकान् उवाच हस्तिपं वाच मेघनादगभीरया अम्बष्टाम्बष्टमार्गं नो देह्यवक्रममाचिरं नो चेत् सुकञ्चरं त्वात्यनयामि यमसाधनम् एवं निर्वत्सितो अम्बष्टः कोविदं गजम् चोदयामास कृष्णाय कालान्तकं यमोपमं हरीन्द्रस्तम् अवितृत्य हरेण तरसा गृहीत करात् विकलतः स्वामं निखात्यङ्ग्रीष्वलिबलीयत निहत्यङ्ग्रीष्वलीयत संकृतस्तव चक्षाणुः प्राणदृष्टिः स केशवम् परामृशत्वपुष्करेण स प्रसख्य विनिर्गतः पुच्छः प्रकृत्यादिबलं तरुष पञ्चविंशतिं यशगश्चः यदा नागं सुवर्णः इवलीलयः स वज्रावर्तमानः सव्य दक्षिणदो अच्युतः अप्राम्यमानः सोतत्सनेव बालकः तदा अभिमुखम् अप्यत्यः पाणिना आहत्य वारणं रात्रवन् पादिकामास स्पृश्यमाणः पदे पदे सदावणिगणिका भूमः पदित्वः ससोत्थितः तं मत्वा पदितं कृतौ तन्ताप्यं स अहडत् क्षितिं स्वविक्रमे प्रतिहतः कुञ्जरेन्द्रो अत्यमर्षितः चोद्यमाण महामात्रे कृष्णमप्यत्रवत्पुरुषा तमापदन्तमासत्यः भगवान् मधुसूदनः निकृत्यपाणिनः हस्तं पादयामास बोधरे पदितस्य पदाक्रम्य मृगन्त्रयबलेलयः तन्दमुत्पाट्य निधेनेपम हस्तिपांश्चाहनद्धरिः हृदगं त्वमुत्सृज्यः तन्दपाणिः समाविशत् असंयस्तं विषाणो अशुङ् मदबिन्दुभिरङ्कितः विरडस्वेद कणिका वदनाम्बुरुः बभौ हृदौ गोपः कतिपयैर्बलदेव जनार्दनः विविशतु राजन् काशदन्तवरायुधौ मल्लानाम् अश्विनृणां नरवरः स्त्रीणां स्मरो मूर्तिमान् गोपानं स्वजनो असतमक्षितिभुजां शास्ता स्वपित्रो शिशुः मित्रभोजपदे विराड विदुषां तत्त्वं परमयोगिनां वृष्टिनां परदेवतेति विदितो रङ्गगतः साकृजः अदं कुवलया पीडं दृष्टः तावविदुर्जयोः कंसो मनस्यवि तथा पृशम् उत्विविचे नृगः तौरेजितरङ्गगतो महाभुज विचित्रवेषापरणा शगम्बरौ यदा धरा उत्तमवेषधारिणव मनःशिवन्तौ प्रभया निरीक्षिता उत्तमपुरुषव जनः मञ्चस्थिता
नागर राष्ट्रगा नृप प्रकर्ष बेहोत् कलितक्षणाननाः प्रभो पवर्न तुप्ता नयनस्तदाननम पिबन्त इव चक्षुप्यं लिहन्त इव जिह्वयः जक्रन्त इव नासाप्यं श्लिष्यन्त इव बाहुभिः वोच परस्परं देवै यदा द्रष्टुं यदा श्रुतं तत्र गुणमादुर्य प्राकल्प्य स्मारिता इव यदो भगवता साक्षात् हरे नारायणस्य हि अवतीर्णा विहांसेन वसुदेवस्य वेस्मनिः केशवः किल वेदे व्यक्त्यं जातनिधश्च गोकुलं कालमेदं वसन् गूढः बभृतिः नन्तवेस्मनि बोधनानेन नीतान्तं चक्रवातश्च दानवः अर्जुनवत् गुह्यकेशि धेनुगान्यश्च तत्पिताः गावसबालये तेन दावाग्निः परिमोचिताः काळीयो तमिदकल्पयन्तश्च विमदस्कृतः सप्ताहस्तेन ततो अत्रिप्रभुरमुना वर्षवादा शनिप्यश्च परित्रादं च गोकुलं गोप्यस्य नित्यमुदित हसिते प्रेक्षणं मुखं पश्यन्त्य विविधां तावां तरन्ति स्माशमं मुदा वदन्त्यनेन वंशायम यदोः सुबहुविश्रुतः श्रियं यशो महत्त्वं च तप्स्यते परिरक्षितः अयं चास्याकृजः श्रीमान् रामः कमललोचनः प्रलम्बो निखदो येनः वत्सको ये बहादयः जनेष्वेवं ब्रुवाणेषु दूर्येषु रणदत्सु च कृष्ण राम समाभाष्य साणुरः वाक्यमप्रवृत्ति हे नन्तसोनो हे राम भवन्तो वीर सम्मदौ नियत कुशलव श्रुत्वः राज्ञा आहुदौ तदुक्षणा प्रियं राज्ञा प्रकुर्वन्त्यः सयोः विन्तन्ति वै प्रजः मनसा कर्मणा वाचा विविरिदमनो अन्यथा नित्यं प्रमदिता गोपः वत्सपाला यदा स्फुटं मनुष्यमल्लयुक्तेन क्रीडन्तश्चारयन्ति गाः तस्मात् राज्ञा प्रियं योजं वयं च करवामहे भूतानेन प्रसिदन्ति सर्वभूतमयो नृपः तन्निशम्य प्रवृत्त कृष्णो देशकालोचितं वचः नियुक्तमात्मनो अभिष्टं मन्यमाणः अभिनन्त्य च प्रजा भोजपतेरस्यः वयं चाभिमवनेचरः हरवाम प्रियं नित्यं तन्नः परमानुग्रहः बाला वयं तुल्यबलिः क्रीडिष्यामः यदोचितं भवेन्नियुक्तमाधर्मः स्पृशन्मल्ल सभासदः चाणुरमुवाच न बालो न किशोरस्त्वं बलश्च बलिनाम्बरः एव हदो येनः सकर्षत्रिपसत्त्वभूत् सत्त्ववृत् अस्म भवद्भ्यं बलिभिर्योत्तव्यं नाणयो अत्र वै मयि विक्रमवार्ष्णेय बलेन सह मुष्टिकः श्रीहरे नमः शर्मः गोपिका जीवनस्मरण गोविन्द गोविन्द अथ चतुस्सत्परिंशत्यः शेषुवाच एवं चर्षित संकल्पः भगवान् मधुसूदनः आससादात चाणूरमुष्टिकं रोहिणीसुतः हस्ताप्यं हस्तयोर्बद्ध्वा पत्यं जैवच्च पादयोः वचकर्ष दुरन्योजं असख्य वजिगीषय्वा हरत्नित्यं जाणप्यं चैव जारणः सरः श्रेष्ठ रसोल् हस्ताप्यं हस्तयोर्बद्ध्वा पद्यं जैवच्च पादयोः वशकर्ष दुरान्योन्यम् असख्य वजिगीषया हरत्नित्यं जाणुप्यं चैव जारणः सरः शेष्णो रसोस्तावन्यन्यम् अभिचक्नुदुः परिभ्रमण विक्षेपं परिरम्भा पपाततैः उत्सर्पणावसर्पणैश्चान्यन्यम् प्रत्युरन्तदाम उत्तापणिर् उन्नयनैश्चालनिः स्थापनिरपि परस्परं जिगीषन्तौ अवचक्रुदुरात्मनः तत् फलाबलवत्युत्तं समेतः सर्वयोषधः वोच परस्पर राजन् साणुगम्बा वरोदसः महानयम वदाधर्म येषां राजसभासदां ये बलाबलवत्युत्तम आज्ञान् विच्छन्ति वश्यतः वज्रसारसर्पाङ्गो मल्लौ शैलेन्द्रसन्निभौ चादिसुकुमाराङ्गौ केशरवः नाप्तयौवनौ धर्मवेदक्रमख्यस्य समाजस्य ध्रुवं भवेत् यत्र धर्मसमुत्तिष्ठेन्न स्थेयं तत्र कस्यचित् न सभां प्रविशेत् प्राज्ञा सभ्यदोषान् अनुस्मरन् विप्लवन्नक्षः नरः किल्बिषम् अश्नुते
वल्कतः सत्यमभिदः कृष्णस्य वदनाम्बुजं वीक्षतं समवायुक्तं पद्मकोशं विवाम्बुभिः किं न पश्यति रामस्य मुखमादाम्रलोचनं मुष्टिकं प्रतिसामर्शं हाससंरम्भ शोभितं पुण्यावदब्जबुभो यदिगमर्जुलिङ्गं गूढः पुराणपुरुषो वर्णचित्रमाल्यः पापालयन् सकबलः पणगंश्च वेणं विक्रीडयाञ्चति गिरित्रयम् अमार्चिताङ्गृः गोप्यस्तभं हिमाचरण यतमुष्य रूपम लावण्य सारम असमर्थम अनन्य चित्तम पिबन्ति अनुसभाविं दमं दुराभं एकान्तताम प्रससः श्रिय ऐस्परस्य या दोहने अवहनने मधुलोबलेव प्रेङ्गङ्ग नार्बरुदितो क्षण मार्जनादो गायन्ति चैनम् अनरक्तदियो अश्रुकण्ठ्यो धन्यविरस्त्रियः पूर्वक्रमचित्तयानाः प्रादर्विजातिर्वजितः आविशतश्च सायमभिः समं कोणगतो अस्य निशम्य वेणम निर्गम्य दूर्णम् अबला परिभूरिपुण्यः पश्यन्ति सस्मितमुखं सदयावलोकम् एवं प्रभाषमाणासु श्रेषो योगेश्वरो हरिः शत्रुं हन्तुं मनश्चक्रे भगवान् प्रदर्शभः सपया स्त्रीविग्रहः श्रुत्वा पुत्रस्नेहसुचा आतुरौ पितरौ अन्वतप्येतां पुत्रयोरबुधौ बलं तैस्तनियुक्तं विविधैरर्चितेद्धरौ युधादः यदान्यन्नं तदेव बलमुष्टिकौ भगवत् कातृनिष्पादिर् वज्रनिष्पेषनिष्ठुरिः चाणुरोः पच्यमाणाङ्गुः मुहुक्लानि अभावः स सेनवेह उत्पत्त्य मुष्टिकृत्य करावभः भगवन्तं वासुदेवं कृत्वा रक्षस्याबादद नाचरत् तत्प्रहारेण मालाहद इवत्तिभः बह्वनिगर्ह्य चाणुरं बहुशो रामयन् हरिः भूपृष्ठे बोधयामास तरसाक्षेण जीवितं यशस्ताकल्प यशशक्रेन्द्रध्वज इवावदत् तदैव मुष्टिकस्पर्वं स्वमुष्ट्याभिहदेन वै बलभद्रेण मरणा करेणाभिहदो वृषं रवेपितः स रुद्रमत्वमन् मुहुदात्युतः यसु अवदो युवस्ते पादाहद इवाङ्गुरिपः तथा कूढमनुप्राप्तं रामः प्रहृतं बलः अवधिल्लीलयः राजेन सावक्त्यं वाममुष्टिना दर्श्यभिः सलः कृष्णपादावहद शीर्षकः त्रिधा विदीर्णस्तोषलकः उवावपि निवेदितो चाणुरमुष्टिके क्रोढे सले दोषलके हदे शेषं प्रदत्रिपुरमल्लः सर्वे प्राणपरित्सवः पवन् वयस्यान् आकृष्य दैः संसृज्य विजहृतुः वाद्यमानस्य दुर्यशो वल्कन्तौ रुदनूपुरौ ध्यानः प्रजक्षुषुः सर्वे कर्मणः रामकृष्णयोः हृदे कंसं विप्रमुख्याः साधवः साधु सात्वितिः खदेषु मल्लभज्येषु पितृदेषु च भोजरात्र्यन्यवारयत् स्वदूत्यानि वाक्यं चेदमुवाचः यत्सारयदुर्पत्तः वसुदेवात्मजौ पुरात् धनं हरदगोपाणं यन्तं पत्नीद दुर्मतिम वसुदेवस्तु गोदुर्मलः अन्यदाम् आस्पसत्तमः मुखसेना पिता चापि चाणकः परपक्षः एवं विगतमाणे वैः कंसे प्रकुविदो अव्ययः लकिक्नोत्पत्त्य ततः मंचमुत्तुंगम् आरुहत् तमाविशन्तम् आलोक्यः मृत्युमात्मनः आसनात् मनस्विः सहसोत्थाय जगृहे स्व आसीच्चर्मणि तं गर्कपाणिं प्रसरन्तमासस्यनं यतः दक्षिणं सव्यमम्बरे समग्रहीत् दुर्विषहोक्रदेजः यदो रखं दक्षसुध प्रसख्यः ग्रहकेशेषु चलद्गिरीडं निवात्य रङ्गोपरि तुङ्गमञ्चात् तस्योपृष्टात् स्वयम् अब्जनाभः पपाद विस्पाश्रय आत्मतन्त्रः तं संबरेदं विचकश्च भूमः हरिर्यदेवं जगतो विपश्यतः हाकेति शब्दः सुमहं तदाभूत् उदीरित सर्वजनैर्नरेन्द्रः स नित्यतद्विघ्नं धिया रमेश्वरं पिबन् वदन् वा विचरन् स्वसन् अतः स चक्रायुधमक्रतो यस्तदेव रूपं दुरवापमाप तस्यानुज प्रातराष्ट्रः गङ्गन्यक्रोधकादयः आप्यतापन् अभिकृतो प्रातर्निर्वेशकारिणः
तदादिरपसांस्तांस्तु तदादिरपसांस्तांस्तु संयत्तान् रोहिणी सतः अहन परिकमुत्यम्यः पशुनिव वृखादिभः नेतुन्तपयोग्यमिः ब्रह्मेशात्य विभूतयः पुष्पैः करन्दस्तं प्रेतः सशंसुर्नन्दतु स्त्रियः येषां स्त्रियो महाराज सुहृन्मरणदुःखिताः तत्रापि विनिक्तन्त्यः शेषान् यश्रुविलोचनाः शयनन् वेदशय्यायां पदेनालिङ्क्य शोचतीः विलेपः सुस्वरं नादः विसृजन्त्यो महोशुचः हा नादप्रिय तद्मग्नः करुणानादवत्सलः तया हदेन निखता वयन्ते सगृहप्रजाः तया विरहिता पत्यः पुर्यं पुरुषशवः न स्ववेद न स्वपदिः वयमेह निवृत्तोत्सवमङ्गला अनागसंतमबोधनं कृतवान् द्रोहमुल्पणं तेन मां बोधसं देदुः बोधतको लभेदसं सर्वेषामिह बोधानां येष हि प्रभोऽप्ययः क्वप्त च तदवत्यायी न क्वचित् सुखमेदते शेषगोच राजयोषित आश्वास्य भगवान् लोकपावनः रामहुर्लौकिकीं संस्थां हदानं समकारयत् मातरं पितरं चैव मोचयित्वाद बन्धनात् कृष्ण मातरं पितरं चैव मोचयित्वाद बन्धनात् कृष्णराम भवन्तादे सरसा आस्पृश्य पादयोः देवकी वसुदेवश्च विज्ञाय जगदीश्वरौ तदसम्बन्तनौ पुत्र सस्वजादे न शङ्कितौ इति श्रीमद्भागवते महापुराणे संहितायां दशमस्कन्धे पूर्वार्थे कंसवधो नाम चतुश्चत्वारिंशः अध्यायः श्री हरि नमः शरणं गोविंद गोविंद अपरं पडिला अद पंचचत्वारिंशः अध्यायः शेषगोवाच पितरौ उपलब्धार्थः विदित्वा पुरुषोत्तमः महाबोधिति यदा मायां तदान जडमोहिनीं श्री हरि नमः शरणं गोविंद गोविंद जय जानकांत स्मरण जय राम राम जय जानकांत स्मरण जय राम राम गोविंद गोविंद जय जानकांत स्मरण जय राम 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 सौ मंदिर साधु मंदिर की जय राम राम कृष्ण वासुदेव राम राम नमः भगवते राम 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 श्री रामनाथ सिंह की जय श्रीमद् भागवत भगवान की जय सौर साधु मंडल की जय राम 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 கொஞ்சம் நிறுத்திப்போம் இன்னைக்கு இதோட படிக்க முடியாது பொழுது போச்சு நாளைக்கு தான் படிக்கணும் பார்க்கலாம் பகவான் எப்படி வராங்க பார்க்கலாம் இன்றைக்கே முடிச்சா படிக்கலாம் ஆனால் பொழுது போச்சு அதனால் ஒன்றும் பண்ண முடியாது சரி பார்க்கலாம் எப்படி பகவான் வைக்கிறான்னு பார்க்கலாம் राम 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 श्री रामनाथ सिंह की जय श्रीमद् भागवत भगवान की जय राम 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 गोपिका गोविंद गोविंद जय जानकांत जय राम राम हर पार्वतीपति हर महादेवा सिद्धिविनायक स्वामी की जय आंजनेय स्वामी की जय सकल साधुमंडली की जय श्रीमद् भागवत भगवान की जय आंजनेय स्वामी की जय सकल साधुमंडली की जय राम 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 உண்மையான பாகவதர் வாக்குல பாகவதம் கேட்கணும். அது மாதிரி யாருன்னா ஆசை இல்லாதவங்க, உலக பொருள் ஆசை இல்லாதவங்க, பாகவதத்தில் உண்மையான பக்தி உள்ளவங்க யாருன்னா கிடைப்பாங்களா? அவங்க வாக்கில் பாகவதம் கேட்டால் தேன் மாதிரி நிற்கும். ராம ராம